नमः। सर्वेभ्यः नमो नमः। नमो नमः। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। इदानीं प्रारंभं कुर्मः। अस्तु महोदय, प्रारंभं प्रारंभं कुर्मः। नमो नमः। नमो नमः महोदय। ओम माता पितरौ नमामि। ओम गुरुभ्यो नमः। ओम उपस्थित ज्ञान वृद्धानां शिरसा नमामि। सभायै नमः। सर्वेभ्यो नमो नमः। दैव प्रार्थना कृत्वा स्वस्ति वाचनान् वदित्वा अग्रे गच्छामः। ओम गणानां त्वा गणपतिगं वदामहे। कविं कवीनामुपवश्रवस्थमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्मूतिभिः सीदसादनम्। ओम महागणाधिपतये नमः। ओम प्रणो देवी सरस्वती वाजे भर्वाजिनीवती धीनामभित्रियवतु। ओम वाग्देव्यै नमः। ृहंत्री महादंति वक्त्रापि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चितेका षडास्या हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम्। ओम शं नो मित्रशं वरुणः शं नो भवद्वर्यमाः शं न इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः। नमो ब्रह्मणे। नमस्ते वायो। त्वमेव प्रत्यक्षं ब्रह्मासि। त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि। व्रतं वदिष्यामि। सत्यं वदिष्यामि। तन्मावतु तद्वक्तारमवतु। अवतु माम् अवतु वक्तारम्। ओम शांति शांति शांति। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। सर्वेभ्यो पुनः स्वागतं करोमि। यदि संस्कृते भारतीय वैज्ञानिक शास्त्र पठनं पाठनं करोमि चेत् स्वाभाविकतया वयं शास्त्रज्ञानेन सह अस्माकं देशस्य संस्कृति आचार विचारः बौद्धिक चिन्तनं जीवन विधानं पुराण इतिहास ज्ञानं अपि प्रापितुं शक्नुमः। वर्तमानकाले बहुभिः तन्त्रज्ञाः संस्कृतग्रन्थे ये विषयाः सन्ति तानि अध्ययनं कर्तुम् इच्छन्ति, किन्तु संस्कृतज्ञानलोपकारणेन अनुवादग्रन्थान् स्वीकृत्य अवधानं करोति। संस्कृतभाषापण्डिताः ये सन्ति तेषु अधिकांशः जनाः वैज्ञानिकतन्त्रज्ञानविषये रुचिः च ज्ञानं बहुशः नास्ति। अस्माकं देशस्य वैज्ञानिक च संस्कृतिपरम्परायाः परिरक्षणं वर्धनं च अस्माकं हस्ते एव सन्ति। अन्यदेशु आगत्य अस्माकं भारतीयशास्त्राणां संरक्षणं वृद्धिं च कोऽपि न करिष्यति। किन्तु अस्य कार्यक्रमस्य उद्देश्यः केवलं पूर्ववैभवस्य प्रचारम् एव नास्ति। वेदवाणी उद्घोषयति आणो भद्राकृतवो यन्तु विश्वतः। पुराणमित्येव न साधु सर्वं न चापि काव्यं नवमित्यवध्यं संसः परीक्ष्यान्तरद्भजन्ते मूढपरप्रत्ययत्नेन ज्ञेयबुद्धिः इति आधुनिककविना द्विसहस्रवर्षपूर्वमेव महाकविकालिदासकः मालविकाग्रमित्रे काव्ये अवदत्। आधुनिककाले बाबा दयोम् महोदय 1968 वर्षे देहल्याम् अवदत्, इन द एंड वी विल कंसर्व ओनली व्हाट वी लव, वी विल लव ओनली व्हाट वी अंडरस्टैंड एंड वी विल अंडरस्टैंड ओनली व्हाट वी आर टॉट। भारतस्य संस्कृत मूलान् दृढीकरवामः चेत् भारतवर्ष अश्वत्थवृक्षस्य वर्धनं भवेत् तथा वयं नवः पुरुषं दीप्तम्। अतः संस्कृते संस्कृतशास्त्रग्रन्थान् अधीतामः इति एष कार्यक्रमस्य उद्देशः अस्ति। एष नूतनः प्रयत्नः संस्कृतभारत्या अखिलभारतीयप्राविधिकशिक्षापरिषत् सहयोगेन IIT इन्दोरे कुर्वन् स्म। अखिलभारतीयप्राविधिकशिक्षापरिषत् अस्य पाठ्यक्रमस्य मुख्यप्रायोजिका अस्ति। तेषां कृतज्ञतां प्रकटीकरोमि। अहं श्री प्रमोदपण्डितमहोदयं श्रीमती मयूरी फड्के भगिनीं श्री प्रवेश महोदयं प्रति कृतज्ञः अस्मि। यदि ते संभाषणवर्गम् उत्साहेन न चालयन्ति चेत् एष कार्यस्य उद्देशः सफलं न भवति। पुनः मम हार्दिक कृतज्ञतापूर्वेण सादरं नमस्करोमि। आदरणीय गुरुवर्यः रामसुब्रह्मण्यन् महोदयाय साञ्जलिबद्धं नमस्करोमि।
नमस्कारान् समर्पयामि। श्री डॉक्टर महोश महोदयाय कृतज्ञतापूर्वेण सादर नमस्कारान् समर्पयामि। भवद्भ्यः सर्वे अभिनन्दनानि दास्यामि। कृपया अग्रे गत्वा कठोर परिश्रमं करोतु। संस्कृत भारतीय शास्त्र विज्ञान पंडिताः भूयास्तः। अहं संस्कृत छात्र एव अस्मि। भाषादोषान् कृपया क्षम्यतां। भवन्तः सर्वेभ्यो पुनः सादरं नमामि। स्वस्ति। महोदय कृपया कक्षां चालयतु। नमो नमः। अत्र सम्प्रति अस्माभिः लीलावत्याः अध्ययनार्थं प्रयासः विधीयमानो वर्तते। तत्र च गण्टिमहाशयैः अन्येभ्यश्च यः प्रयत्नः विहितः स प्रयत्नः नितरां श्लाघनीयः। अद्यत्वे अस्माकं तु भारतीय अद्यत्वे अस्माकं तु भारतीय शास्त्राणां परिचयः विशिष्य गणितसम्बन्धी ये ग्रन्थाः वर्तन्ते अन्ये च वैज्ञानिक अंशाः ये प्रतिपाद्यन्ते येषु ग्रन्थेषु तेषाम् अध्ययने बहवः न प्रवृत्ताः वर्तन्ते। इदानीं एषः कार्यक्रमः तेषां ग्रन्थानाम् अध्ययने ये बद्धश्रद्धाः तेभ्यः सर्वेभ्यः अवकाशं दातुं प्रवृत्तः वर्तते इति ये एतदर्थं कार्यं कृतवन्तः तेभ्यः कार्तज्ञं निवेदयामि। अथ च ये अत्र समागताः तेभ्यः सर्वेभ्यः हार्दिकं स्वागतं व्याहरामि। अयञ्च कार्यक्रमः लीलावती अध्ययनाख्यः मया अस्मच्छिष्येण इदं प्रथमतया प्रायः पञ्चदशवर्षेभ्यः प्राक् महेशनामा तिरुपतौ अधीत विद्यः गणितशास्त्रे ज्योतिषशास्त्रे च अध्ययनं कृत्वा अत्र पुनः दृढम् अध्येतुं समागतः। अयं तु महेशः वस्तुतः अस्मत्प्रथमशिष्यः, अतः महान् प्रमोदः अस्य विषये। अथ च अस्य वैशिष्ट्यम् एतदपि वर्तते यत् तद्य पद्यरचनाकुशलः, अतः कार्यक्रमम् इमं स्वीयेन पद्येन प्रारभतु इति अहं महेशम् आह्वयामि। श्रीगुरुभ्यो नमः। द्राङ्नस्सूक्तिमुचं व्यनत्तु स गिरं गीर्वाणवन्द्यो रविः। श्रीसरस्वत्यै नमः। आचार्येभ्यः नमो नमः। अस्माकं भारतभूमिः आर्षभूमिः ऋषिभूमिः इति वयं वदामः। ऋषीणां ज्ञानपरम्परां वयं प्राप्य वयम् अस्माकं जीवनं चालयामः। ऋषिज्ञानं ऋषिप्रणीतं ज्ञानं यदस्ति तत् सर्वजनानां हितकारकम् अस्ति, सर्वजनहिताय च अस्ति। यथा इन्दोरस्थ भारतीयप्रौद्योगिकीसंस्थानस्य ध्येयवाक्यम् अस्ति सर्वजनहिताय च, तत् भारतीयं ज्ञानं सर्वजनहिताय अस्ति इति अपि इदानीम् अयं कार्यक्रमः बोधयति। अतः इदं सर्वजनहितज्ञानं यदस्ति भारतीयं ज्ञानं गणितज्ञानं शास्त्रज्ञानम्, एतद् अस्माभिः अवश्यं प्राप्तव्यम् अस्ति। अतः अयम् उपक्रमः अस्माभिः प्रकल्पितः अस्ति। अतः तदाधृत्य वयम् अत्र किं कुर्मः इति एवं पद्यमाध्यमेन किञ्चित् वक्तुम् इच्छामः। सर्वजनहितज्ञानं सर्वजनहितज्ञानम् आर्षभारतबोधितं सर्वजनहितज्ञानम् आर्यभास्करबोधितम्।
यद् आर्षभारतेन बोधितम् अस्ति यद् ज्ञानं सर्वजनहिताय अस्ति तद् आर्यभटाद्यैः भास्कराचार्यादिभिः च बोधितं च अस्ति अतः तादृशं गणितम् अत्र प्रस्तुमः सर्वजनहितज्ञानम् आर्षभारतबोधितं परिगणय्य महत्तत् गणित प्रस्तुमो गणितं मुदा वयं मुदा संतोषेण यत् महत् इति परिगण्यते तादृशं गणितं शास्त्रम् अत्र प्रस्तुमः अत्र तस्य प्रस्तुतिं कुर्मः परिगणय्य महत्तत् प्रस्तुमो गणितं मुदा तत्र गणितशास्त्रं महद् अस्ति तर्हि तस्य गणितशास्त्रस्य व्याख्यानानि उपलभ्यन्ते तर्हि तादृशेभ्यः व्याख्यानेभ्यः विशेषान् विषयान् आदाय वयं तत् अत्र चर्चां करिष्यामः अस्माकं ज्ञानवर्धनं च करिष्यामः अतः बुधवरप्रणीतेभ्यो ग्रन्थेभ्यो दाय रोचकान् तत्र व्याख्यानकर्तारः सन्ति गणेशदैवज्ञाः मुनीश्वराचार्याः इत्यादयः बुधवराः श्रेष्ठाः बुधजनाः यद् व्याख्यानं कृतवन्तः तेषां ग्रन्थेभ्यः रोचकान् विषयान् आदाय विषयान् सविशेषांस्तु विशदीकृत्य सादरं तान् रोचकान् विशिष्टान् विषयान् रोचकान् विषयान् अत्र आदाय वयं विशदरूपेण प्रस्तुतिं करिष्यामः अतः अस्मिन् कार्यक्रमे सर्वेभ्यः स्वागतं धन्यवादः इदानीं तत्र लीलावत्याः यद् मङ्गलपद्यं तेन अस्माभिः प्रारभ्यते सत्रम् इदं तु वस्तुतः ज्ञानसत्रं यस्मिन् लीलावत्याः अवबोधः यावच्छक्यम् अस्माभिः क्रियते त्रिंशत् घण्टा काले तत्र सम्पूर्णस्य ग्रन्थस्य अध्ययनं तावत् दुश्शकमेव अतः यावच्छक्यम् अग्रे प्रसरामः तत्र मङ्गलान्तानि मङ्गलादीनि च कार्याणि भवन्ति इति अस्माकं सम्प्रदायः तं सम्प्रदायमनुरुध्यैव सर्वे ग्रन्थकाराः तत्र आदौ मङ्गलपद्यं रचयन्ति तत्र लीलावतीकृद्भिः भास्कराचार्यैः एकं मङ्गलपद्यं यद् रचितं तदिदानीं प्रदर्श्यते इदानीं पद्यं वाचयामि युष्माभिः पुनः वक्तुं शक्यते तदनन्तरम् अस्य व्याख्यां पश्यामः प्रीतिं भक्तजनस्य योजनयते प्रीतिं भक्तजनस्य योजनयते विघ्नं विनिघ्नं स्मृतः विघ्नं विनिघ्नं स्मृतः तं वृन्दारकवृन्दवन्दितपदम् पामतङ्गाननम् पाटीं सद्गणितस्य वच्मी पाटीं सद्गणितस्य वच्मी चतुरप्रीतिप्रदां प्रस्फुटां संक्षिप्ताक्षरकोमलामलपदैः संक्षिप्त
अत्र इदं पद्यं तावत् गणेश नमस्कारात्मकम् इति कुतः अवगम्यते इति चेत् इतः अवगम्यते तत्र मतङ्गाननम् इति अत्र लिखितमस्ति अहं मतङ्गाननं नत्वा इति कथयति अहं मतङ्गाननं नत्वा किं करोमि इत्युक्तौ सद्गणितस्य पाटीं वच्मि इति वदति सद्गणितस्य पाटीम् अहं वच्मि किं कृत्वा वच्मि मतङ्गाननं नत्वा वच्मि कीदृशो मतङ्गाननः इति सर्वं वर्ण्यते पूर्वार्थेन अस्मात् मङ्गलपद्यात् इदमवगम्यते यत् भास्कराचार्यस्य इष्टदेवता तावत् विघ्नेश्वरः इति तत्र निर्विघ्नपरिसमाप्त्यर्थम् आदौ मङ्गलपद्यवाचनं क्रियते तच्च मङ्गलपद्यं शिष्यशिक्षायै ग्रन्थतो निबध्यते इति एतत् सर्वं तत्र अस्माकं सम्प्रदायसिद्धः विषयः अत्र सूचितः मङ्गलं शिष्यशिक्षायै इदञ्च पद्यं शार्दूलविक्रीडितवृत्तेन निर्मितमस्ति यस्मिंश्च वृत्ते एकस्मिन् पादे ऊनविंशत्यक्षराणि भवन्ति तत्र शार्दूलविक्रीडितवृत्तेन निर्विघ्नचिकीर्षार्थं प्रतिजानीते प्रतिजानीते इत्यस्य अर्थः प्रतिज्ञां करोति इति कः प्रतिज्ञां करोति भास्कराचार्यः प्रतिज्ञां करोति इति व्याख्याता कश्चन वक्ति तत्र मतङ्गाननं मतङ्गशब्दः गजवाचकः भवति तथा च मतङ्गमिव आननं यस्य सः मतङ्गाननः विघ्नेशः इति प्रसिद्धः तत्र विघ्नं विनिघ्नन् स्मृतः इति तत्र सर्वेषु कार्येषु प्रतिबन्धकं यद्भवति तस्य विघ्नशब्देन अभिधानं भवति यत् प्रतिबध्यते तत् कार्यं येन प्रतिबध्यते स विघ्नः तादृशविघ्नस्य नाशनेनैव तृप्तिः भवति तथा च विघ्नं विनिघ्नन् प्रीतिं भक्तजनस्य योजनयते तत्र विघ्नविघटनद्वारा अयं प्रीतिं जनयते केषां प्रीतिम् इत्युक्तौ यैः स्मृतः तेभ्यः इत्यर्थः तथा च विघ्नं विनिघ्नन् स्मृतः तं वृन्दा इदानीं श्रूयते आमां श्रूयते महोदय कदा कदा प्रभृति न श्रुतं कदा स्थगितं वृन्दारकवृन्दवन्दितपदम् इति ज्ञातं न वा आमां ज्ञातं महोदय भवतु वृन्दारकवृन्दवन्दितपदम् इत्युक्तौ देवतासमूहैः वन्दितपदम् इति मतङ्गाननस्य विशेषणं तथा च विघ्नेश्वरः न केवलं मनुष्यैः नमस्कृतः अपि तु देवतासमूहेनापि वन्द्यो भवति इत्ययमपि
महोदय म्यूट अस्ति So this is a right now muted. In this we can hear and speak now. So from this only we speak. श्रूयते महोदय इदानीं श्रूयते भवतु आम् श्रूयते महोदय इदानीं कियत् कियत् पर्यन्तं श्रुतं वृन्दारक वृन्द वन्दित पदम् इत्यादिपदं श्रुतं वा न वा आम् वृन्दारक वृन्द वन्दित पदं तत् तावत् पर्यन्तं तावत् पर्यन्तं अतः पूर्वं श्रुतं आम् इदानीं तत्र पाटीं सद्गणितस्य वच्मि चतुरप्रीतिप्रदां प्रस्फुटां संक्षिप्ताक्षरकोमलामलपदैर् लालित्यलीलावतीम् इति कथयति. तत्र अहं सद्गणितस्य पाटीं वच्मि. तत्र पाटी इत्युक्तौ परिपाटी इत्यर्थः. तत्र कथं गणितम् अस्माभिः ज्ञातव्यं, केन प्रकारेण गुणनं कर्तव्यं, केन प्रकारेण विभागः कर्तव्यः, केन प्रकारेण वर्गः आनेयः इत्यादि ये ये विषयाः गणितग्रन्थे प्रतिपाद्यन्ते तेषां पाठीमहं वच्मि इति कथयति चतुरप्रीतिप्रदां प्रस्फुटाम्. अहं प्रस्फुटं वच्मि इत्यपि कथयति. अहं प्रस्फुटं वच्मि इत्युक्तौ तत्र एते तत्र तत्र हेतुगर्भविशेषणानि इति संस्कृतभाषायाम् उच्यन्ते. तादृशानि भवन्ति. तस्य व्याख्या अग्रे क्रियते मया. तत्र लालित्यलीलावतीम् इति ग्रन्थस्य नाम अत्र सूचितमस्ति. वस्तुतः लीलावती इति ग्रन्थस्य नाम अस्मात् पदप्रयोगादेव तत्र अस्माभिः कल्प्यते इति भाति. तत्र लीलावती इति शब्दस्यापि व्युत्पत्तिः कथं भवितुमर्हति इति अग्रे मया वर्ण्यते. सम्प्रति तु केवलं लीलावतीं वच्मि इति स्वीकुर्मः. तत्र लालित्यलीलावतीम् इत्युक्तौ लालित्यशब्देन सौन्दर्यम् अस्माभिः ज्ञायते. तत्र ललितस्य भावः लालित्यम्. तत्र संक्षिप्ताक्षरकोमलामलपदैः कथनमेव अत्र सौन्दर्यम् इति अर्थः ध्येयः भवति. तत्र प्रकृते पद्ये ये ये स्वरस्य भूताः अंशाः वर्तन्ते तेषाम् अवगमनात् प्राक् सामान्यतः अयमपि विषयः शास्त्रग्रन्थानाम् अध्ययने बोध्यते. अन्येषां ग्रन्थानाम् अध्ययनेऽपि एते अंशाः उच्यन्ते कदाचित् अध्यापकैः. अत्र नियमेन एते अंशाः वर्ण्यन्ते. के ते अंशाः इत्युक्तौ तेषां नाम अनुबन्धचतुष्टयम् इति. तत्र अनुबन्धचतुष्टयस्य सूचना कर्तव्या इति कृत्वा तत्र आदौ तत्र ग्रन्थकाराः प्रयतन्ते. तत्र वेदान्तशास्त्रस्य अध्ययने अथातो ब्रह्मजिज्ञासा इति सूत्रमादाय तत्र अनुबन्धचतुष्टयं कथं प्रतिपादितम् इति आचार्याः प्रतिपादयन्ति. एवम् अस्मिन्नपि गणितशास्त्रे तत्र अनुबन्धचतुष्टयं किं भवितुमर्हति इति अस्मिन्नेव पद्ये प्रतिपादितं यथा तथा इदानीं पश्यामः. तत्र को विषयः प्रतिपाद्यते इति तत्र पाटीं सद्गणितस्य इति पदप्रयोगेन तत्र सूचितमस्ति. पाटीं सद्गणितस्य वच्मि इति कथयति. तथा च तत्र सद्गणितमेव अत्र अस्माभिः बोध्यते इति सूचितम्. तस्मात् यस्य अध्ययनं यस्य बोधनं तस्यैव ज्ञानं स्यात् इति गणितस्य अनेबल टु हियर
तत्र चतुरप्रीतिप्रदां प्रस्फुटाम् इत्यादि विशेषणानि इदानीं परित्यज्य पाठ्यन्तर्गतं गणितज्ञानमेव अत्र प्रयोजनम् अस्य शास्त्रस्य अध्ययनेन. सम्बन्धः इत्युक्तौ सामान्यतः यः अवगम्यते प्रतिपाद्यप्रतिपादकभावः अनेन ग्रन्थेन इदं प्रतिपाद्यते. किं प्रतिपाद्यते? गणितज्ञानं प्रतिपाद्यते इति अनयोः सम्बन्धः. तत्र अत्र के अधिकारिणः भवन्ति? यूयं सर्वे अधिकारिणः भवन्ति. ये इदानीं जिज्ञासवो भूत्वा इदानीं कक्षायां प्रविष्टाः गणितशास्त्रप्रतिपादितार्थजिज्ञासुः अत्र अधिकारी. तथा च तत्र अनुबन्धचतुष्टयम् अनेन पद्येन सूचितम् इत्युक्त्वा इदानीं किञ्चित् अग्रे गम्यते. तत्र अस्य ग्रन्थस्य बहवो व्याख्यातारः सन्ति. यतः इदं पुस्तकम् अत्यन्तं रमणीयं वर्तते अतः बहुभिः आचार्यैः, इदानीं गीता इति वर्तते भगवद्गीता, तस्य शतशः व्याख्यानानि उपलभ्यन्ते. कुतः? तत्र ग्रन्थस्य तादृशव्यामोहजनकत्वं वर्तते. तद्वत् लीलावत्याः तादृशव्यामोहजनकत्वं वर्तते इति कृत्वा तत्र बहवः तत्र व्याख्यां कृतवन्तः. तेषु अन्यतमः मुनीश्वरनामा कश्चन आसीत्. तद्व्याख्यायां केचन नूतनाः विषयाः प्रतिपाद्यन्ते. तान् विषयान् तत्र तत्र वयं बोधयामः. तत्र सः मुनीश्वरः तत्र विचित्रवर्णनं करोति. किं करोति इत्युक्तौ सद्गणितस्य पाटीं वच्मी इति. तत्र पाटीशब्दः द्व्यर्थकः भवति. परिपाटी इति कश्चन अर्थः, प्रक्रिया, प्रोसीजर्, मेथड् इति आङ्ग्लभाषायां यदुच्यते तदपि पाटीशब्देन अभिधीयते. गणितशास्त्रे तत्र अरिथ्मेटिक् नाम्ना यदस्माभिः अभिधीयते तस्यापि पाटीशब्देन व्यवहारः वर्तते. परिभाषा, पारिभाषिकमिदं शब्दं, पारिभाषिकः अयं शब्दः भवति पाटीशब्दः. तत्र पाटीं वच्मि इति उक्त्वा सद्गणितस्य पाटीं वच्मि इति वर्तते. तत्र सद्गणितस्य पाटी परिपाटी इति प्रोसीजर् इति यदि स्वीक्रियते पाटीशब्दार्थः तर्हि सद्गणितस्य पाटीं वच्मि इति कथनेन असद्गणितस्य व्यावृत्तिः क्रियते वा? असद्गणितमिति किमपि स्याद्वा? वस्तुतः असत्पुरुषः स्यात्, असद्गणितं तु न स्यात्. अतः तत्र सद्गणितस्य इत्यर्थः अन्यथा वर्णनीयः इति विचिन्त्य एतैराचार्यैः कश्चन प्रयत्नविशेषः विहितः. तत्र गणितस्य विभागः गण्यते, सङ्ख्यायते तद्गणितम् इति सामान्यतः गणितशब्दव्युत्पत्तिः प्रदर्श्यते. सङ्ख्यायते तत्र कौण्टिङ्ग् इति सामान्यतः व्यवहारः क्रियते. तत्र सङ्ख्यानं तत्र व्यक्तसङ्ख्याम् आदृत्य अव्यक्तसङ्ख्याञ्च पुरस्कृत्य कर्तुं शक्यते. व्यक्तसङ्ख्या नाम अरित्मेटिक् इति स्पष्टं, सो 27, 48 इत्यादि निर्देशः यदा क्रियते अष्ट सप्तविंशतिः, इदानीं भवतां वयः कः इत्यादि युष्माभिः पूर्वमेव व्यवहारसंस्कृते ज्ञातुं स्यात्. तत्र तादृशस्य निर्वचनं यदा क्रियते तदानीं व्यक्तसङ्ख्या अभिहिता भवति. तत्र अव्यक्तसङ्ख्या नाम एक्स् वै झड् इति अल्जिब्रा नाम्ना यदस्माभिः अवगम्यते तत् अव्यक्तगणितम् इति व्यवक्रियते. तथा च व्यक्तगणितम्, अव्यक्तगणितं, गोलगणितम् इत्यादि तत्र शास्त्रकृद्भिः विवेकः क्रियते. अत्र पाटीशब्देन व्यक्तगणितस्य व्यवहारः क्रियते इति पाटीगणितम् इत्यपि कस्यचित् ग्रन्थस्य नाम वर्तते पूर्वाचार्यैः रचितस्य. अत्र सद्गणितशब्देन, सत् इत्युक्तौ यस्य परिमाणविशेषः अस्माभिः अवगतः सः सच्छब्देन अभिधीयते इति एते आचार्याः कथयन्ति. सतः सतः स्वरूपेण विद्यमानव्यक्तस्य इत्यर्थः इति रचयन्ति.
इति स्वरसम एतद् व्याख्यान अर्थात सद्गणितस्य पाठीम् इत्युक्तो अहम् अस्मिन् ग्रन्थे व्यक्तगणितम् इति अन्यैः यदुच्यते तस्य विस्तारः क्रियते मया इत्येम अभिप्रायः तत्र संख्या संबंध संकरणादिक्रमः कर्मणः पाठी परिपाठीम् इति इति कर्तव्यतां वच्मि इति कर्तव्यता नाम कथम् एषा प्रक्रिया अस्माभिः ग्राह्या इति प्रक्रियां वच्मि इति प्रतिज्ञां करोति इदानीं कश्चन संशयः उदेति तत्र एते भास्कराचार्यस्य पूर्वाचार्याः वर्तन्ते न वा वर्तन्ते अवश्यं तैः प्रतिपादितो विषयः न वा यदि प्रतिपादितः पुनः प्रतिपादनं कुतः भवता क्रियते इति प्रश्नः उदीयते तस्य समाधानं किं स्यात् इति पद्येनानेनैव सूचितम् इति तत्र कथयन्ति संक्षिप्ताक्षरकोमलामलपदैः वच्मि तत्र संक्षिप्ताक्षरकोमलामलपदैः वच्मि तत्र पूर्वाचार्यैः किम् एवं न कृतम् इति स्यात् तत्र संक्षिप्ताक्षरकोमलामलपदैः पूर्वाचार्यैः कृतं न वा इत्युक्तौ तत्र बहवो विशेषाः अत्र उक्ताः संक्षिप्तं यथा भवति तथा वच्मि संक्षिप्ताक्षरैः वच्मि कोमलपदैः वच्मि अमलपदैश्च वच्मि इति तत्र यथा वा दोषः न स्यात् तथा बोधयामि यथा वा सारल्यं स्यात् तथा बोधयामि यथा वा पदलालित्यं स्यात् तथा बोधयामि अथ च तत्र विस्तरशः अस्माभिः तत्र यथा वा केवलं तत्र शब्दरटनेन प्रयोजनं नास्ति तद् अत्र पश्यामः वयं तत्र संक्षिप्तकथनम् इति अस्माकम् आचार्याणां या शैली वर्तते सा अनितरसाधारणीया अतः एतादृशगुणविशेषविशिष्टः अयं ग्रन्थः भवति इति सूचयित्वा तेन पूर्वाचार्यैः यद्यपि कृतम् अथापि एते विशेषाः तत्र नोपलभ्यन्ते इति द्योतयति तत्र द्योतनं क्रियते तत्र साक्षात् न कथनं किन्तु द्योत्यते तत्र अनेनैव हेतुना तत्र चतुरप्रीतिप्रदा च भवति इति कथयति चतुरप्रीतिप्रदाम् इति प्रयोगः अत्र कृतः चतुरः इति शब्देन तत्र बुधः सामान्यतः विशेषज्ञः यः भवति सः चतुरशब्देन अभिधीयते स्किल्फुल् क्लवर् इत्यादि तत्र अर्थः ग्राह्यः भवति चतुरप्रीतिप्रदां यद्यपि पूर्वाचार्यैः पाठी रचिता अथापि एतादृशगुणविशेषः तत्र नास्ति इति हेतोः चतुराः अपि प्रीतिमन्तो भवेयुः इत्येवम् अभिप्रायः प्रस्फुटां वच्मि लालित्यलीलावतीं वच्मि एतादृशपदैः अहं लालित्यलीलावतीं वच्मि तत्र तत्र एतादृशपदैः वर्णनमेव अत्र लालित्यम् एतादृशपदैः वर्णनमेव अत्र लालित्यं सौन्दर्यम् अस्य ग्रन्थस्य इदानीं पश्यतु अस्य ग्रन्थस्य प्रारम्भः येन पद्येन कृतः तस्मिन्नेव पद्ये बहवः अंशाः इदानीं रमणीयाः अंशाः उपलभ्यन्ते अत्र पश्यतु वृन्दारक वृन्दवन्दितपदम् एतत् सर्वम् अल्लिट्रेशन् इत्युच्यते आङ्ग्लभाषायां शब्दालङ्कारः तत्र सर्वत्र लीलावत्यां शब्दालङ्कारः प्रसृतः वर्तते तत्र वृन्दारक वृन्दवन्दितपदं वन्द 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 इति तत्र पदत्रयस्य आवृत्तिः अत्र भवति तथा च अस्य अनुप्रासः इति नाम तादृशः अलङ्कारः सर्वत्र लीलावत्यां प्रसृतो वर्तते इति युष्माभिरेव अवगम्येत अग्रे अथ च पश्यतु लालित्यलीलावतीम् इत्यत्रापि लकारचतुष्टयम् अत्र उपलभ्यते अत्रापि पश्यतु संक्षिप्ताक्षरकोमला तत्र एवं तत् तत्र सर्वत्र विघ्नं विनिघ्नन् इत्यादि तत्र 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 प्रासः बहु उपलभ्यते इति एतावता अत्र ज्ञातं चेत् पर्याप्तम् अनन्तरम् अत्र कश्चन अलङ्कारविशेषोऽपि भवति ओहो एतत् त्यक्तव्यम्
अत्र कश्चन अलङ्कारविशेषोऽपि वर्तते इत्युक्त्वा अनन्तरम् अन्ये विषयाः अग्रे अस्माभिः अवगम्यन्ते. अत्र पश्यतु मदङ्गारणमिति शब्दप्रयोगः कृतः. तत्र मदङ्गस्य अयं स्वभावः वर्तते इति युष्माभिः प्रायः अवगतः स्यात्. कः स्वभावः मदङ्गस्य इत्युक्तौ यथेच्छं गमनम् इति अयं स्वभावः. मदङ्गः गजः इति शिरः कम्पयित्वा यथेच्छं भुङ्क्ते. तत्र यस्य कस्यापि वचनं न शृणोति, स्वयं स्वच्छन्दं प्रवर्तते इति मदङ्गस्य अयं स्वभावः. तत्र कविभिः अपि अन्यत्र वर्ण्यते, यथा वा काकः श्वा वा आगत्य यद्दीयते तत् झटिति गृह्णाति, तद्वत् मदङ्गः नैव गृह्णीयात्. तत्र महता प्रयासेन अस्माभिः तत्र मदङ्गः भोजनीयः वर्तते. तद्वत् तत्र तत्र स्वच्छन्दप्रवृत्तिः, तत्र मतङ्गस्य अयं विशेषः. तत्र मतङ्गारणमिति पदप्रयोगः विघ्नेशस्य कृते कृतमस्ति. तत्र यथा वा स्वच्छन्दं प्रवर्तते तद्वत् ममापि स्वच्छन्दप्रवृत्तिः ग्रन्थरचनायां भवतु इति अमुमर्थं द्योतयितुं मतङ्गारणमिति शब्दप्रयोगः कृतः इति भाति. तत्र अलङ्काराणां मध्ये अर्थालङ्कारेषु परिकराङ्कुरः इति कश्चन अलङ्कारः वर्तते. तत्र परिकराङ्कुरालङ्कारस्य लक्षणम् एवं भवति. तत्र उदाहरणपूर्वकम् अहं कथयामि. अलङ्कारपरिकरः इति कश्चन अलङ्कारः, साभिप्राये विशेषणे, साभिप्राये विशेष्ये तु भवेत् परिकराङ्कुरः इति. तत्र अत्र विशेष्यपदं मतङ्गारणमिति, तत्र एतत् सर्वं विशेषणं, वृन्दारकवृन्दवन्दितपदम् इत्यादिकं तत्र विशेषणं, मतङ्गारणमिति विशेष्यपदं. तत्र विशेष्यपदे तत्र उदाहरणम् एवं भवति, चतुर्णां पुरुषार्थानां दातादेवश्चतुर्भुजः इति वर्ण्यते. तत्र चतुर्भुजः इति विशेष्येण तत्र देवतानिर्देशः कृतः. तत्र चतुर्णां पुरुषार्थानां दातादेवश्चतुर्भुजः इति पदप्रयोगः. तत्र यतः चत्वारः पुरुषार्थाः वर्तन्ते, तत्र चतुर्भिः हस्तैः अयं दातुं प्रभवति इति इममर्थं द्योतयितुं प्रत्येकेन हस्तेन प्रत्येकं पुरुषार्थम् अयं दातुम् एककालावच्छेदेन प्रभवति इति द्योतयितुं, नो चेत् इदं दत्त्वा इदं दत्त्वा इदं दत्त्वा इति दानं करणीयं भवति. अतः चतुर्णां पुरुषार्थानां दातादेवश्चतुर्भुजः इति साभिप्राये विशेष्ये तु भवेत् परिकराङ्कुरः. तद्वत् इदानीं ग्रन्थरचनायां प्रवृत्तस्य भास्कराचार्यस्य यथा गजस्य स्वच्छन्दा प्रवृत्तिः भवति, तद्वत् मदीया वाकवी स्वच्छन्दा प्रवहतु इति मम अभिप्रायं द्योतयितुम् अयं शब्दः प्रयुक्त इव भाति इति अत्र परिकराङ्कुरालङ्कारः अर्थालङ्कारः शब्दालङ्कारश्च उभयं वर्तते इति प्रथमपद्ये एव तत्र ग्रन्थस्य स्वारस्यं कथं स्यात् इति बोधयित्वा अस्मान् अग्रे नयति भास्कराचार्यः. इदानीम् अग्रिमः यो भागः स्लैड् कथं स्टक् इदानीं महेशः किञ्चित् बोधयेत् तत्र भास्कराचार्यस्य जन्मदिनविषये अन्यच्च किमपि. वयं जानीमः भास्करः लीलावत्याः प्रणेता रचयिता अस्ति इति. भास्कराचार्यः कदा आसीत्, तस्य जन्मसंवत्सरः कः आसीत् इति इदानीं पश्यामः. सांवत्सरस्य भास्करस्य जन्मसंवत्सरः, सांवत्सरः इत्युक्ते ज्योतिषिकः, यः संवत्सरविषये मुहूर्तादिविषये कालविषये बोधयति सः सांवत्सरः. सांवत्सरः अर्थात् ज्योतिषिकः, भास्करः ज्योतिषिकः. तस्य जन्मसंवत्सरः कः इति वयं द्रक्ष्यामः. सामान्यतः
कवीनां विषये संस्कृत कवयः अथवा पूर्वतन विद्वांसः ये अवर्तन्त तेषां जन्म संवत्सरः अथवा तेषां विषये बहु किमपि विस्तृत रूपेण न उपलभ्यते केषाञ्चित् उल्लेखः स्वग्रन्थे एव भवति अत्र भास्कराचार्येण स्वस्य सिद्धांत शिरोमणि नामके ग्रन्थे स्वस्य जन्म संवत्सरः उल्लिखितः अस्ति अत्र श्लोकः एवम् अस्ति रसगुणपूर्णमहि समशकनृपसमये अभवन् ममोत्पत्तिः रसगुणवर्षेण मया सिद्धांत शिरोमणि रचितः अत्र रसगुणपूर्णमहि इति एका संख्या अस्ति श्लोकेषु संख्या निर्देशार्थं कश्चन उपायः आश्रितः ज्योतिषग्रन्थेषु तत्र भूतसंख्या इति तेः नाम भूतसंख्या इत्युक्ते अस्माकं पुरतः यानि वस्तूनि दृश्यन्ते पंचभूतेषु अथवा विशिष्टानि वस्तूनि यानि दृश्यन्ते तेषां संख्यया सह संबंधः भवति अधुना चन्द्रः इत्युक्ते एकः चन्द्रः अतः चन्द्रः इत्युक्ते एकम् इति संख्या तथैव आकाशः इत्युक्ते शून्यम् इति अथवा तस्य पर्यायपदानि यानि सन्ति तस्य शून्यवाचकत्वं भवति नेत्रम् इत्युक्ते नेत्रे द्वे भवतः अतः नेत्रे इति कथयति चेत् द्वे इति संख्ये कर्णौ इत्युक्ते द्वौ बाहु इत्युक्ते द्वौ बाहु इति एवं निर्देशः तथैव इदानीम् अत्र रसगुणपूर्णमहि इत्युक्ते रसः इत्युक्ते षड् षड् रसाः सन्ति षड् रुचयः अतः रसः षड् गुणाः त्रयः भवन्ति अतः गुणः इत्युक्ते त्रीणि इति संख्या सत्व रजस्तमो गुणाः अतः पूर्णम् इत्युक्ते शून्यं महि इत्युक्ते भूमिः एकम् इति संख्या तेन बोध्यते अतः इदानीम् अत्र षट् त्रीणि शून्यम् एकम् इति संख्याः विपरीतदिशा अस्माभिः पठनीयं तदा 1036 इति एषः वर्षः शकवर्षः इत्युच्यते शालिवाहनशककालः शालिवाहनशककालस्य इदानीम् अधुना उपयुज्यमान सामान्य ईसवी इति यद्वदामः तस्य च अष्टसप्ततिवर्षाणां भेदः 78 years अतः एवं 1114 इति कामन् एरा भवति तस्मिन् समशकनृपसमये शालिवाहनशकराजा तस्मात् यः कालगणना या कालगणना आरब्धा तस्मिन् एतस्मिन् वर्षे मम उत्पत्तिः अभवत् अहं जन्म प्राप्तवान् इति भास्कराचार्यः वदति तथैव मया कदा सिद्धान्तशिरोमणिः रचितः इत्यपि अस्मिन् श्लोके वर्णयति रसगुणवर्षेण मया सिद्धान्तशिरोमणिः रचितः इति अत्र शिरोमणिः रचितः इत्यत्र सन्धिः भवति शिरोमणी रचितः इति रसगुण रसः इत्युक्ते षट् गुणः इत्युक्ते त्रयः अतः षट् त्रिंशत् इति संख्या भवति अतः मम षट्त्रिंशत्तमे वयसि अहं सिद्धान्तशिरोमणिं रचितवान् इति सिद्धान्तशिरोमणेः अन्ते सः भास्कराचार्यः कथयति एवं जन्मसंवत्सरं वयं ज्ञातुं शक्नुमः अतः भूतसंख्या इति संख्याविधानम् अपि अस्माभिः ज्ञातव्यम् एतादृशग्रन्थानाम् अध्ययनसमये तत्र पूर्वस्मिन् पद्ये कैश्चित् तत्र लिखितमस्ति सूचितं तत्र पूर्वस्मिन् पद्ये रस इति शब्देन तत्र प्रसिद्धाः रसाः षट् भवन्ति तत्र न्यायशास्त्रे वा भवतु
आयुर्वेदशास्त्रे वा भवतु तत्र मधुर अम्ल लवण मधुर अम्ल लवण कटुकषाय तिक्त भेदात् षड्विधा मधुर अम्ल लवण कटुकषाय तिक्त भेदात् षड्विधा इति रहस्य परिगणना इदानीं अग्रिमे पद्ये तत्र भास्कराचार्यः पूर्वाचार्याणाम् उपजीव्यत्वं वर्णयति तत्र उपजीव्य उपजीवकभावः इति उच्यते तत्र अस्माभिः जीवने स्वतन्त्रतया सर्वदा सर्वत्र विहर्तुं न शक्यते तत्र वयं सर्वे परतन्त्रा भवेम तत्र पारतन्त्रञ्च बहुधा भवितुम् अर्हति इदानीम् उद्योगकर्ता कश्चन अत्र अयं नियुक्तः इत्युक्तौ तेन यदुच्यते तदनेन श्रोतव्यम् इति भवति पूर्वं तु तत्र ये धनिकाः आसन् तेषां सविधे गत्वा विद्वांसः स्वीय पाण्डित्यं प्रदर्श्य अनन्तरं तेन यद्दीयते तेन तृप्ताः भवन्ति स्म तदानीं सः उपजीव्यः भवति अयम् उपजीवकः भवति तत्र यं प्रति अयं दिदृक्षते सः उपजीव्यः यः दिदृक्षते सः उपजीवकः इदानीं चार्वाकपक्षी वर्तते चेत् तत्र मेघेन यज्जलं चातकपक्षी तत्र मेघेन यत् जलं दीयते तत् तस्य उपजीव्यं भवति अयम् उपजीवकः भवति तद्वत् उपजीव्योपजीवकभावः तत्र भास्कराचार्यैः तत्र आदौ एवं वर्ण्यते सिद्धान्तशिरोमणौ कृती जयति जिष्णुजः पुनः जयन्ति ललितोक्तयः प्रथिततन्त्रसद्युक्तयः समवलोक्य येषां कृतिः भवति मादृशः अप्यतनुतन्त्रबन्धेऽल्पधीः अत्र पश्यतु भास्करः कथयति अल्पधीः अहम् अल्पधीः इति आत्मानं वर्णयति तत्र अस्य विनयस्य पराकाष्ठ्यं द्योतयति एतत् तत्र कालिदासोऽपि आदौ कथयति खलु कुसूर्यप्रभो अंशः क्वचाल्पविषयामतिः दिदीर्षुर्दुस्तरं मोहात् उडुबेनास्मि सागरम् इति कथयति अत्र तद्वत् तत्र भास्करः मन्दः कवीशः प्रार्थी इति कालिदासः कथयति तद्वत् अल्पधीः इति आत्मानं वर्णयति इति भास्कराचार्यः अल्पधीः अस्माकं विषये का कथा अल्पधीः भवतु इदानीं तत्र तन्त्रबन्धे इत्युक्तौ इदानीं शास्त्रकरणे तन्त्रशब्देन अत्र शास्त्रम् अभिधीयते अतनुतन्त्रबन्धे अल्पधीः मादृशोऽपि इति तत्र विशेषपदप्रयोगः ईवन् पीपल् लैक् मी हाव् एण्टर्ड् इति कथयति कथं तव प्रवृत्तिः यदि अल्पधीः तर्हि तव कथं प्रवृत्तिः जाता इति पृच्छा स्यात् खलु अतः कथयति अयं मार्गः पूर्वाचार्यैः कल्पितः तेन मार्गेण अहं गच्छामि इति कथयति पूर्वाचार्याः के यद्यपि बहवः आचार्याः आसन् अथापि द्वित्रान् अत्र उदाहरति तत्र पश्यतु प्रथमतः अनेन निर्दिश्यते गणकचक्रचूडामणिः इति विशेषणपुरस्सरं कश्चन निर्दिष्टः कः निर्दिष्टः जिष्णुजः
इति कः जिष्णुजः इत्युक्तौ ब्रह्मगुप्तः अत्र पश्यतु अत्र अस्माभिः एवं कल्पना कृता तत्र भास्कराचार्यः वस्तुतः अग्रे अस्माभिः वर्ण्यते तत्र विबुधाभिवन्दितपदः इति अन्यैः वर्ण्यते अयं भास्करः यः वस्तुतः विबुधाभिवन्दितपदः वर्तते अत्यन्तं प्रथितः सः ब्रह्मगुप्तं वर्णयति गणकचक्रचूडामणिः इति ब्रह्मगुप्तविषये बहुभिः न श्रुतं स्यात् कदाचित् युष्माभिः आर्यभटविषये श्रुतं स्यात् आर्यभटः भास्करः इति इमौ अत्यन्तं प्रसिद्धौ परन्तु ब्रह्मगुप्तः कश्चन यः आर्यभटसमनन्तरमासीत् आर्यभटस्य कालः तत्र अस्माभिः 476 कामन्यरा इति उच्यते तत्र अयं जनितः आर्यभटः ब्रह्मगुप्तस्य तदनन्तरं प्रायः प्लस् 150 इयर्स् भवति अस्य कृतिः प्रायः 628 इति सामान्यतः उच्यते तस्मिन् काले अस्य रचनायाः कालः इति आचार्यैः निर्णीतः वर्तते तद्भवतु इदानीं तदुत्तरकालवर्ती ब्रह्मगुप्तः गणकचक्रचूडामणिः इति वर्ण्यते तत्र गणकचक्रस्य चूडामणिः चूडामणिः इत्युक्तौ इदानीम् एतत् गणकचक्रम् इति वयं स्वीकुर्मश्चेत् तस्य चूडामणिरिव अत्र प्रकाशते ब्रह्मगुप्तः गणकचक्रचूडामणिः तदपेक्षया अयं डालर् वत् प्रकाशते भास्कराचार्यः पृथक् अन्यत् ततोपि उज्ज्वलः अयम् अस्य भूषणस्यापि भूषणं भवति तद्वत् भास्कराचार्यः अत्र तत्र तस्य ग्रन्थस्य अध्ययनेन युष्माभिरेव आगम्यते तद्भवतु इदानीं तत्र गणकचक्रचूडामणिः इति तत्र ब्रह्मगुप्तः वर्णितः जिष्णुजो नाम अस्य पिता जिष्णुः इत्यर्थः जिष्णुः जिष्णुगुप्तः इति तस्य व्यवहारः वर्तते जिष्णुगुप्तः जिष्णुः इत्युक्तौ कः जेतुं शीलं यस्य सः जिष्णुः इति शब्देन अभिधीयते भवतु सः जिष्णुजः गणकचक्रचूडामणिः कृति जयति तत्र अनन्तरं वदति जयन्ति ललितोक्तयः प्रथिततन्त्रसद्युक्तयः वराहमिहिरादयः तत्र वराहमिहिरेण यद्यपि तत्र सिद्धान्तग्रन्थः इति कोऽपि न लिखितः अथापि बृहत्संहिता इति कश्चन ग्रन्थविशेषः लिखितः अत्र अन्येपि तत्र जातकसम्बन्धिविषयाः अन्येतैः लिखिताः वर्तन्ते तत्र वराहमिहिरादयः इत्यनेन अन्येपि तत्र श्रीधराचार्यः श्रीपतिः इत्यादयः ये पूर्वाचार्याः आसन् तेषां ग्रन्थान् समवलोक्य दट् इस् वेरि इम्पार्टेण्ट् समवलोक्य इत्युक्तौ अवलोकनं नाम दर्शनं सम्यग् अवलोक्य इत्यर्थः तत्र तत्र आपाततः अध्ययनेन किमपि प्रयोजनं नास्ति सूपर्फिशियल् नालेज् इति उच्यते आपाततः अध्ययन तत् तेन प्रयोजनं नास्ति अतः कथयति समवलोक्य येषां कृतीः कृतीः इत्युक्तौ तैः रचिताः ये ग्रन्थाः ते निर्दिश्यन्ते तान् सर्वान् अधीत्य अयं कृती भवति कृती भवति इत्युक्तौ कृतार्थो भवति इत्यर्थः कृती भवति मादृशोऽपि तत्र भास्कराचार्यः तत्र तत्पूर्वाचार्याः ये आसन् ते मम कथम् उपजीव्याः वर्तन्ते तेषाम् अध्ययनेनैव अयं कृती जातः अतः प्रकृतग्रन्थरचनायां प्रवृत्तः भवामि इति तत्र स्वीयविनयं पूर्वाचार्याणां तत्र प्रामुख्यं तत्र आगमः इति उच्यते अस्माकं सम्प्रदाये तत्र तत् परम्परया आगम्यते इति तादृशज्ञानस्य परम्परागमनम् अपि अत्र द्योत्यते तत्र भास्कराचार्ये इदानीं तत्र केचन पूर्वाचार्याः ये आसन् तेषां विषये महेशः प्रस्तौ अधुना वयं भास्करपर्यन्तान्
प्रमुखान् गणितशास्त्र विधः ये आसन् तेषां विषये अत्र द्रक्ष्यामः. लगधः इति अत्यन्तं प्राचीनः ज्योतिर्विद् आसीत्. तस्य कालः सम्यक् तत्र निर्णेतुं न शक्यते. वेदाङ्गज्योतिष नामकः ग्रन्थः तेन प्रणीतः. अयमेव अत्यन्तं प्राचीनग्रन्थः अस्माकम् अधुना उपलभ्यते. तदनन्तरं शुल्बसूत्रकाराणां ग्रन्थाः लभ्यन्ते. शुल्बसूत्राणि इत्युक्ते तत्र यज्ञवेदीनां निर्माणार्थं यद्गणितम् अपेक्षितं तादृशानां रेखागणितानां विवरणं तत्र वर्तते. तत्र शुल्ब इत्युक्ते रज्जुं स्वीकृत्य तत्र मापनं क्रियते. तत्र विविध आकृतीनां निर्माणं यज्ञवेदिकानां निर्माणं कथं कार्यं तत्र विविध आकृतयः काः भवन्ति एतादृशं विवरणं तत्र वृत्तात् चतुरस्रं कथं प्राप्तव्यं चतुरस्रात् वृत्तं प्रति परिणमनं कथं कार्यम् इत्यादि विवरणानि इतोपि अन्य विषयाश्च तत्र वर्तन्ते. अनन्तरं वृद्धगर्गः इति तत्र तेषा वृद्धगर्गस्य वचनानि अन्यैरपि सङ्गृह्य स्वस्वग्रन्थेषु निबद्धानि सन्ति तानि अपि दृश्यन्ते. वररुचिः इति चन्द्रवाक्यस्य प्रणेता प्रायशः तत्र चतुर्थे शताब्दौ आसीदिति मन्यते. अस्माकं समीपे उपलभ्यमानः सम्पूर्णः कश्चन गणितग्रन्थः अथवा ज्योतिषग्रन्थः इत्युक्ते आर्यभटीयम्. तत्र एषः महान् आर्यभटः प्रथमः इत्युच्यते. कश्चन द्वितीयः आर्यभटः अपि अस्ति तदनन्तरकालीनः. अस्य कालः आसीत् 670-400 वर्षं 476. अत्र ज्योतिषशास्त्रं सम्पूर्ण ग्रन्थरूपेण सम्यक् अस्मभ्यम् उपलभ्यते. आर्यभटानन्तरम् आगतः उत्तरवर्ती आचार्यः अस्ति वराहमिहिरः, यस्य बृहज्जातकम् इति ज्योतिषग्रन्थः प्रसिद्धः अस्ति. पञ्चसिद्धान्तिका इति पुरातनसिद्धान्तानाम् आकलनं कृत्वा संरक्ष्य अस्मभ्यं प्रादात् वराहमिहिराचार्यः. तदनन्तरं ब्रह्मगुप्तः, तदनन्तरं प्रथमः भास्करः. अनेन महाभास्करीयं लघुभास्करीयम् इति ग्रन्थद्वयं रचितं. तथैव आर्यभटीयस्य व्याख्यानमपि रचितम्. आर्यभटस्य ग्रन्थः अत्यन्तं सान्द्रः अस्ति. तत्र विषयाः संक्षिप्तरूपेण उक्ताः सन्ति. तेषाम् अवगमनार्थं तस्य व्याख्यानम् आवश्यकं. भास्कर प्रथमः भास्करः व्याख्यानं कृतवान् इत्यतः तस्य व्याख्यानम् अवलोक्य वयम् आर्यभटं सम्यक् ज्ञातुं प्रभवामः. तदनन्तरं हरिदत्तः, तेन ग्रहचारनिबन्धनं नामकः ग्रन्थः लिखितः. देवाचार्यः इति कर्णरत्नग्रन्थस्य रचयिता अस्ति. लल्लः इति महान् गणितज्ञः ज्योतिर्विद् आसीत्. शिष्यधीवृद्धिदतन्त्रम् इति तेन एकः ग्रन्थः रचितः. तत्र आर्यभटविषये तत्र यथा वा एकं पद्यं वयं दृष्टवन्तः भास्कराचार्यविषये, रसगुणमही पूर्णा इति. तत्र तद्वत् आर्यभटविषये षष्ट्यब्दानां षष्टिर्यदा व्यतीताः त्रयश्च युगपदाः त्र्यधिका विंशतिरब्दाः तदेह मम जन्मनो तीताः इति आर्यभटः स्वीयविषये रचयति. यथा वा तत्र भास्करेण तत्र रसगुण इति तत्र पूर्वम् अस्माभिः दृष्टम् एतत् पद्यं. रसगुणवर्षेण मया इति अयम् अब्रवीत्. रसगुणवर्षेण मया इति भास्करः अब्रवीत्. तद्वत् आर्यभटः कथयति त्र्यधिका विंशतिरब्दाः इति.
त्र्यधिकाविंशतिः नाम 23 इयर्स् इत्यर्थः तत्र कथयति कल्यब्दात् कलेः प्रारम्भात् षष्ट्यब्दानां षष्टिः 3600 इयर्स् इति अर्थः षष्ट्यब्दानां षष्टिः यदा व्यतीताः त्रयश्च युगपदाः कृतयुगः त्रेतायुगः द्वापरयुगश्च व्यतीतः कल्यब्दे इति अर्थः त्र्यधिकाविंशतिरब्दाः अदेह मम जन्मनोतीताः इति तत्र अस्मात् अस्माभिः अस्मात् पद्यात् अस्माभिः तस्य कालस्य निर्णयः क्रियते तत्र शिष्यधीवृद्धिततन्त्रमिति लल्लोक्तः तत्र पश्यतु ग्रन्थस्य नाम शिष्यधीवृद्धितमिति सो दट् विल् दट् विच् विल् एनेबल् अस् टु एन्हान्स् अवर् इण्टेलेक्ट् इति अयम् अर्थः शिष्यधीवृद्धिततन्त्रम् इति कश्चन ग्रन्थः अनेन रचितः तदनन्तरम् अग्रे तत्र अन्ये आचार्याः आसन् गोविन्दस्वामी इति कश्चन आसीत् तस्य ये ग्रन्थाः वर्तन्ते ते प्रसिद्धाः न भवन्ति परन्तु अयमपि विशिष्टः आचार्यः इति अस्माभिः अवगम्यते तस्य व्याख्यातः इदानीं तत्र महेशेन यदुक्तं तत्र पूर्वं तत्र भास्करः इति कश्चन आसीत् खलु तत्र भास्करस्य ग्रन्थस्य व्याख्यामयं करोति तत्र भास्करस्य ग्रन्थस्य तत्र भास्करेण आर्यभटीयभाष्यं रचितं स्वतन्त्रतयापि केचन ग्रन्थाः रचिताः लघुभास्करीयं महाभास्करीयम् इत्यादि तेषां व्याख्यामयं करोति गोविन्दस्वामी इति तत्र बहवः विषयाः अनेन प्रतिपादिताः अद्यत्वे प्रायः लुप्ताः तेषां अध्ययनपरम्परा सर्वथा लुप्ता अनन्तरं महावीराचार्यः इति कश्चन आसीत् अयं तु वस्तुतः जैनः इति अस्माभिः अवगम्यते तेन रचितस्य ग्रन्थस्य नाम गणितसारसङ्ग्रहः तथा वा सर्ववेदान्तसिद्धान्तसारसङ्ग्रहः इति तद्वत् गणितसारसङ्ग्रहः इति अनेन रचितः विस्तृतः अयं ग्रन्थः वस्तुतः तस्य ग्रन्थस्य आदौ तत्र एकं पद्यम् एवं वर्तते तत्र कुत्र कुत्र गणितस्य उपयोगः भवति इति आदौ तत्र कथयति कामतन्त्रे अर्थशास्त्रे इत्येवं रूपेण सर्वत्र उक्त्वा अनन्तरं कथयति बहुभिर्विप्रलापैः किं त्रैलोक्ये सचराचरे यत्किञ्चित् वस्तु तत्सर्वं गणितेन विना नहि इति कथयति तत्र सर्वत्र प्रायः तत्र पञ्चदश वा विंशति वा तत्र कुत्र कुत्र उपयुज्यते इत्यादिकं छन्दशास्त्रे उपयुज्यते नाटके उपयुज्यते काव्ये उपयुज्यते एतत् सर्वं सूपशास्त्रे उपयुज्यते इन् कुकिङ्ग् आल्सो देर् इस् मेथमेटिक्स् इफ् यु पुट् इम्प्रापर् प्रपोर्शन् देर् इस् औट् मुखे स्थापयितुं न शक्यते बहिरेव स्थापनीयम् अतः सर्वत्र गणितम् उपयुज्यते नौ डेस् एव्रिबडि मेशर्स् ओके वन् टी स्पून् फुल् हाफ् टी स्पून् इत्येवं कृत्वा कुर्वन्ति पूर्वमपि कुर्वन्ति स्म केवलं हस्तेन ग्रहणं स्थापनम् तथा आसीत् प्रयोगः भवतु तत्र सः कथयति सर्वत्र एतदुपयुज्यते इत्युक्त्वा अनन्तरं महावीराचार्यः कथयति बहुभिर्विप्रलापैः किं त्रैलोक्ये सचराचरे यत्किञ्चिद् वस्तु तत्सर्वं यु नेम् एनिथिङ्ग् ऐ विल् टेल् यु वेर् मेथमेटिक्स् इस् इति अयम् अभिप्रायः यत्किञ्चिद् वस्तु तत्सर्वं गणितेन विना नहि इति उद्घोषणां कृत्वा स्वीयं ग्रन्थं प्रारभते अनन्तरं पृथूदकस्वामी इति कश्चन व्याख्याता आसीत् ब्रह्मस्फुटसिद्धान्तस्य प्रसिद्धः व्याख्याता अन्यैः अपि अयम् उद्धृतः वर्तते परन्तु अस्य ग्रन्थस्य सम्पूर्णतः उपलब्धिः नास्ति महता क्लेशेन किञ्चित् अस्माभिः इदानीं महेशेन अन्येन च सः ग्रन्थः अवलोक्यमानः वर्तते पृथूदकस्वामिरचितभाष्यं तत्र कस्य ग्रन्थस्य ब्रह्मस्फुटसिद्धान्तस्य लण्डन्तः अस्माभिः प्राप्यं वर्तते तत् किञ्चित् लब्धम् अनन्तरं वटेश्वरः इति सः तादृशं सिद्धान्तं रचितवान् मुञ्जालः इति मञ्जुलः इति वा उच्यते मुञ्जालः इति वा लघुमानसमिति ग्रन्थः अनन्तरम् अस्य आर्यभटस्य ग्रन्थस्य द्वितीय आर्यभटस्य नाम अल्प आर्यभटः इति लघु आर्यभटः इत्यपि तत्र सः महान् आसीत् अयं लघुः अतः लघु आर्यभटः इत्यपि अयं निर्दिश्यते द्वितीयः तस्य ग्रन्थस्य नाम महासिद्धान्तः इति यद्यपि लघ्वार्यभटः अथापि महासिद्धान्तं रचयति अनन्तरं भट्टोत्पलः इति कश्चन आसीत् स्वतन्त्रः ग्रन्थः अनन्तरं तत्र व्याख्यादिकं विशिष्य अनेन सम्यक् कृतमस्ति अनन्तरं श्रीपतिः इति सिद्धान्तशेखरः
द्विकोटितकरणम् इति अनयोः ग्रन्थयोः नाम भवति सोमेश्वरः इति कश्चन उदयदिवाकरः श्रीधरः इति अन्यः आसीत् पूर्वम् उदयदिवाकरः इति तत्र तस्यापि सुन्दरी इति तत्र व्याख्या तत्र रघुभास्करीयस्य अनेन रचिता अनन्तरम् आगच्छति अस्माकं भास्कराचार्यः यः लीलावत्याः प्रणेता बीजगणितस्य च प्रणेता सो एतादृशग्रन्थस्य एव इदानीम् अध्ययनम् अस्माभिः आरब्धम् तत्र भास्कराचार्येण केचन ग्रन्थाः रचिताः तद्विषये अध्ययनं प्रस्तूयते भास्करस्य कृतिषु तत्र लीलावती इति इदानीम् अस्माभिः साम्प्रतम् अध्येतव्यः ग्रन्थः लीलावती प्राथमिक अङ्कगणितस्य विषयं बोधयति तत्र सङ्कलनं व्यवकलनम् आरभ्य महान्तः विषयाः अपि तत्र वर्णिताः सन्ति तथैव बीजगणितम् इति अव्यक्तगणितं यद् उच्यते आल्जिब्रा इति तस्यापि ग्रन्थस्य प्रणेता अस्ति अयं तत्र सिद्धान्तशिरोमणिः इति महान् ग्रन्थः अत्र ग्रहगणितं गोलगणितम् इति गणितद्वयमपि उक्तमस्ति कथं ग्रहस्थानस्य गणना करणीया कः ग्रहः कुत्र अस्ति इति कथं ज्ञातव्यम् इत्यादि गणितरीत्या ग्रहाणाम् आनयनं तत्र वर्णितम् अस्ति तत्र गोले कथं गणितं द्रष्टव्यम् इत्यादिकं तत्र विवृतम् अयमपि कश्चन सुन्दरः ग्रन्थः सिद्धान्तशिरोमणेः काचित् व्याख्या तेनैव भास्करेण रचिता अत्यन्तं सुन्दरी व्याख्या अस्ति वासनाभाष्यम् इति एतस्य माध्यमेन वयं सिद्धान्तशिरोमणिं सम्यक् अवगन्तुं शक्नुमः तथैव कश्चन कर्णग्रन्थः अस्ति कर्णकुतूहलम् इति सिद्धान्तशिरोमणौ उक्ताः प्रक्रियाः गणितप्रक्रियाः अत्यन्तं बृहत् सङ्ख्यानां गणनाम् अवलम्ब्य भवति बृहत्सङ्ख्यानां स्थाने लघुसङ्ख्याः उपयुज्य कथं लघुप्रक्रियया गणितं कार्यम् इति तत्र कर्णग्रन्थाः वर्णयन्ति तादृशः कश्चन कर्णग्रन्थः अपि तेन रचितः एतत् पञ्चाङ्गकर्तॄणां कृते पञ्चाङ्गस्य निर्माणस्य विषये दिनदर्शिकानिर्माणार्थं च तत्र अत्यन्तम् उपयुक्तं भवति एषः लघुग्रन्थः अस्ति एवं गणितविद् भास्करः एतान् ग्रन्थान् रचितवान् अस्ति तत्र सिद्धान्तशिरोमणिः इति यः ग्रन्थः सः अत्यन्तं प्रसिद्धः ग्रन्थः वर्तते अद्यत्वे सर्वत्र विश्वविद्यालयेषु अयं ग्रन्थः प्रधानतया पाठ्यते यथा लीलावती तथा सिद्धान्तज्योतिषस्य अवगमार्थम् अयं ग्रन्थः सर्वैः पाठ्यते तत्र अध्यायद्वयं वर्तते इति अस्माभिः अत्र निर्देशः कृतः वर्तते तत्र वासनाभाष्यम् इति व्याख्या स्वीयव्याख्या तत्र वासनाभाष्ये तत्र किं क्रियते इत्युक्तौ येन विषयः वास्यते बुद्धौ by which things will get locked into your mind. Tadrisham bhashyam tu. Ataha vasana bhashyam iti anena kalpitam vartate. Upapattihi tatta sarvam varnyate. Bhavatu. Tatra idaniim kashchana sandehaha bahunam bhavitum arhati ataha idaniim kinchit vivriyate maya. Kaischi uchyate lilavati granthaha बीजगणिताख्यः यः ग्रन्थः इमे सिद्धान्तशिरोमण्यन्तर्गते इति स्पष्टं कैश्चित् लिख्यते तत् उपपद्यते न वा इति इदानीं किञ्चित् चिन्त्यते तत्र पश्यतु भास्कर तत्र एकत्र व्याख्यायाम् एवम् उपलभ्यते अतः मया उद्धृतं श्रीमान् भास्कराचार्यः सिद्धान्तशिरोमणिन्नाम ग्रन्थम् शालिवाहनशके तमे रचयामास
तस्य चत्वारः अध्यायाः विलसन्ति इति कथयति. चत्वारः अध्यायाः विलसन्ति, प्रथमः कः अध्यायः इत्युक्तौ लीलावती पाटी इत्यर्थेन व्यवहारः, द्वितीयः कः अध्यायः बीजगणितं, तृतीयः गृहगणितं, चतुर्थः गोलगणितं गोलाध्यायः इत्येवं रूपेण वर्णयन्ति. किमिदं सङ्गच्छते इति इदानीं किञ्चित् चिन्त्यते. अत्र पश्यतु, क्वचिदपि भास्कराचार्येण स्वीये ग्रन्थे रचितेषु ग्रन्थेषु तत्र चत्वारः अध्यायाः अस्मिन् वर्तन्ते इति निर्देशः न कृतः. तत्र कदाचित् निर्देशोऽपि क्रियते. तत्र आर्यभटेन ग्रन्थादौ एव रिच्यते, तत्र एतत् अध्यायत्रय घटितम् इति स्वयमेव तत्र लिखति. तत्र गीतिकापादं परित्यज्य गणितपादः गोलपादः अनन्तरं तत्र मध्ये कालक्रियापादः इति पादत्रयं, तत्र पादत्रये घटितोऽयं ग्रन्थः इति स्वयमेव आदौ वदति आर्यभटः. तद्वत् तत्र भाष्ये कृते तत्र भास्कराचार्यैः क्वचिदपि न सूचितम् इति एको विषयः ज्ञातव्यः. तत्र मास्तु, तत्र व्याख्याने क्वचित् भवितुमर्हति इत्युक्तौ स्वीये व्याख्यानेऽपि क्वचिदपि नोपलभ्यते अयं विषयः. अथ च तत्र यथा वा तत्र अस्माभिः आदौ मङ्गलपद्यानि रच्यन्ते, अयं ग्रन्थः एतदर्थं रचितः इति आदौ अत्र उक्तं खलु, तद्वत् तत्र भास्कराचार्येण यत् आदौ लिखितम् अस्ति सिद्धान्तशिरोमणौ, तत्र आदौ इदं प्रथमतया यदि लिख्यते तथा अनेन रचितं वर्तते, पूर्वं किमपि वर्तते इति उक्त्वा अनन्तरं पूर्वोक्तरीत्या इति क्वचिदपि निर्देशः नास्ति. अतः तस्मादपि पृथक् पृथक् एव इति अस्माभिः अवगन्तुं पार्यते. अन्योपि विषयः मया उच्यते. इदानीं बीजगणिते वयं पश्यामश्चेत् तत्र एवम् एकं पद्यं दृश्यते. आसीन् महेश्वर इति प्रथितः पृथिव्याम् आचार्यवर्यपदवीं विदुषां प्रपन्नः, लब्ध्वा बबोधकलिकां तदगेव चक्रे तज्जेन बीजगणितं लघुभास्करेण. लघुभास्करः इत्युक्तौ बृहद्भास्करः लघुभास्करः इति नास्ति, लघु इति बीजगणितस्य विशेषणम्. I'm going to present algebra in a nutshell to you. This is the abhipraya. Nutshell ityukto tadeva brahat bhakti. Tasya avagamaha bijaganite yeye vishayaha pratipaditaha tan vishayane idanim BSc mathematics va MSc va yana patitam che tamahuya vadatu na karishyati. Aye yete ye vishayaha vartante tatra vastutaha chakravaladik yad vartate solving the second order indeterminate equation. रमणीयतया तत्र प्रतिपादितमस्ति, पूर्वाचार्यैः अपि किञ्चित् प्रतिपादितम्, अनेन रमणीयता तत्र आनीता. अतः तत्र तादृशविषयाः अद्यत्वे नैव बोध्यन्ते, अस्माभिः नैव अवगम्यते. इदानीं तत्र घण्टीमूर्ति वर्तते आयोजकः, सः ऐ ऐ टि मध्ये प्रोफेसर् अस्ति, अहमपि भवामि ऐ ऐ टि मध्ये. माम् आहूय यदि कश्चित् ब्रूयात् इदं गणितं त्वया कार्यम् इत्युक्तौ अहं न करिष्यामि, असमर्थः इत्येव वच्मि यदि मया पूर्वं नाधीतं स्यात्. अतः तादृशाः विषयाः अपि तत्र उपलभ्यन्ते इति मया तावदुच्यते. भवतु, तत्र कुतः इदं पद्यं मया उद्धृतम्? सामान्यतः एषा प्रक्रिया वर्तते. का प्रक्रिया इत्युक्तौ, ग्रन्थस्य समाप्तौ आचार्याः कदाचित् परम्परायाः निर्देशं कुर्वन्ति. यदि बीजगणिताख्यः ग्रन्थः स्वतन्त्रः न स्यात् अपि तु सिद्धान्तशिरोमण्यन्तर्गतः स्यात् तर्हि एतादृशं पद्यं तत्र अनुचितं स्यात्. यु डोण्ट् टाक् अबौट् युवर् आन्सेस्टर् सडन्ली इन् बिट्वीन्. तत्र एषा प्रक्रिया अस्माभिः सर्वत्र उपलभ्यते. ग्रन्थसमाप्तौ प्रायः कदाचित् तत्र मम आचार्याः एते आसन्, अहम् अत्र एतद् गोत्रे उत्पन्नः, मया एवं कृतम् इत्यादिकं तत्र तैः वर्ण्यते. तद्वदेव अत्र वर्णना दृश्यते. अत्र पश्यतु, आसीन् महेश्वर इति प्रथितः, तस्य पितुः निर्देशं करोति,
भास्कराचार्यस्य पितुर्नाम महेश्वरः इति अत्रान् महेशः पाठयति युष्मान् आसीन् महेश्वर इति प्रथितः पृथिव्याम् अनन्तरं कथयति आचार्यवर्य पदवीं विदुषां प्रपन्नः विदुषां प्रपन्नः इत्युक्तौ विदुषां मध्ये विद्वांसः अपि एनम् आचार्यत्वेन मन्यन्ते आचार्यवर्य पदवीं विदुषां प्रपन्नः अनन्तरं भास्करः कथयति लब्ध्वा अवबोधकलिकाम् अवबोधकलिकाम् लब्ध्वा किन्तु कश्चन अवबोधः मया तस्मात् प्राप्तः इति कथयति लब्ध्वा अवबोधकलिकाम् अवबोधो नाम ज्ञानम् इत्यर्थः लब्ध्वा अवबोधकलिकाम् तत एव इत्युक्तौ तत्र तस्माद् यज्ञानं मया प्राप्तम् तमेव ज्ञानं क्रोडीकृत्य इदानीम् अहं बीजगणिताख्यं ग्रन्थं रचितवान् इति सूचयति चक्रे इत्युक्तौ कृतवान् इत्यर्थः तत्र लब्ध्वा अवबोधकलिकां तत एव चक्रे तज्जेन तज्जेन इति पदेन सूचयति अयं तज्जः इत्युक्तौ तस्माज्जातः इत्यर्थः तज्जम् इति प्रयोगः तज्जं तल्लम् इति एतादृशप्रयोगाः वेदान्तग्रन्थेषु उपलभ्यन्ते तस्मिन्नेव लीयते इति तल्लं तस्माज्जातमिति तज्जम् इति प्रयोगः तत्र भवति तज्जेन इत्युक्तौ तत्र महेश्वरजेन इत्यर्थः तज्जेन बीजगणितम् लघुभास्करेण लघुबीजगणितं मया इदानीं कृतम् इति तत्र बीजगणितस्य अन्ते इदं पद्यं श्रूयते एतादृशपद्यं तु ग्रन्थमध्ये कदाचिदपि नोपलभ्यते अतः तत्र अस्मादपि अवगम्यते अतः तत्र एतद् अस्माभिः ज्ञातव्यम् अग्रदेव लीलावत्यामपि तत्र मङ्गलपद्यं दृश्यते ग्रन्थादौ अनन्तरं ग्रन्थादौ यदि एवं स्यात् तर्हि ग्रन्थादौ ये यादृशानि पद्यानि अन्यत्र उपलभ्यन्ते तादृशानि पद्यानि सिद्धान्तशिरोमणौ उपलभ्यन्ते अतः तत्र सः स्वतन्त्रग्रन्थः इत्येव भाति अतः तत्र लीलावत्याः बीजगणितस्य च सिद्धान्तशिरोमण्यन्तर्गतत्वकथनं तु अयुक्तम् इति भाति इदानीं एतदुक्तम् अनन्तरञ्च तत्र लीलावत्याः मनोरञ्जकाः अंशाः बहवः वर्तन्ते तत्र एकम् अहम् अंशम् इदानीं वक्तुम् इच्छामि तत्र पश्यतु अग्रे युष्माभिः किम् अधीयते इदानीं तत्र आङ्ग्लभाषायां तत्र इदानीं टीसर् इति प्रेषयति किञ्चित् आदौ सूचयन्ति खलु तद्वत् अत्र ट्रैलर् टीसर् तद्वत् अत्र इदानीम् एकं पद्यम् अस्माभिः क्रियते तत्र पश्यतु एकं पद्यम् एवम् अस्ति तच्च उदाहरणरूपेण दीयते भास्करेण कस्य उदाहरणरूपेण गुणकर्मणः इति उच्यते क्वाड्रेटिक् इक्वेशन् इति अस्माभिः आङ्ग्लभाषायाम् उच्यते तस्य उदाहरणरूपेण एकं पद्यं रचितम् इदानीं त्वं वद अहं वदामि बाले मरालकुलमूलदलानि सप्त बाले मरालकुलमूलदलानि सप्त बाले मरालकुलमूलदलानि सप्त तीरे विलासभरमन्थरगाण्यपश्यम् तीरे विलासभरमन्थरगाण्यपश्यम् तीरे विलासभरमन्थरगाण्यपश्यम् कुर्वच्च केलिकलहं कलहं सयुग्मम् कुर्वच्च केलिकलहं कलहं सयुग्मम् कुर्वच्च केलिकलहं कलहं सयुग्मम् शेषं जले वदमरालकुलप्रमाणम् शेषं जले वदमरालकुलप्रमाणम् शेषं जले वदमरालकुलप्रमाणम् मरालशब्देन गीस् इति आङ्ग्लभाषायां यदुच्यते तद् गृह्यते गीस्
तत्र प्रश्नः कः मरालकुलप्रमाणं वदा इति प्रश्नः टेल मी व्हाट इज द टोटल काउंट ऑफ गीस इत्यर्थः मरालकुलस्य प्रमाणं किं प्रमाणम् इत्युक्तौ मेशर् मेशर् इत्युक्तौ नंबर् इत्यर्थः कुल इत्यनेनैव समूहः इति ज्ञायते तत्र एकस्मात् कुलात् आगतम् इति सो दे आल्सो सी डॉग्स हैव देयर ओन ग्रुप गीस विल हैव देयर ओन ग्रुप सर्वेषां यथा इदानीं मध्ये सोसैटी मध्ये भवति तद्वत् लेफ्टिस्ट विल हैव वन ग्रुप इवन इन वन इंस्टिट्यूशन दे विल ओनली जॉइन विद फॉर टी एवं रूपेण भवति खलु तद्वत् मरालकुल प्रमाणम् इति तत्र उच्यते तत्र मरालकुल प्रमाणं मह्यं वद तत्र कुलं कथं घटितं वर्तते कथं तत्र तेषां तत्र यथा वा अस्माभिः साक्षात् दृश्यते तथा अत्र वर्णयति तत्र किं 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 करोति इत्यादि तत्र पूर्वं वर्ण्यते बाले इति सम्बोधनं काञ्चन बालिकां मनसि निधाय कथयति ओ लिटिल् डियर् गर्ल् इत्यर्थः बाले अहम् इदं दृष्टवान् इति स्टोरी टेल्लिङ्ग् इति उच्यते खलु तद्वत् अत्र भवति मेथमेटिक्स् थ्रू स्टोरी टेल्लिङ्ग् तत्र बाम् आहूय अयं कथयति मया किं कृतम् अहम् अपश्यम् ऐ सा इति कथयति किं किम् अपश्यम् इत्यादि विषये तत्र उच्यते मरालकुलमूलदलानि अत्र मरालकुल इति आदौ प्रयोगः क्रियते इदानीं तत्र अन्तेपि तस्यैव प्रश्नः कुतः यत् न लिखति ओहो तत्र मरालकुलमूलदलानि मरालकुलस्य मूल मूलशब्देन स्क्वयर् रूट् इति आङ्ग्लभाषायाम् यदुच्यते तदेव मूलशब्देन अभिधीयते सामान्यतः वर्गमूलमेव गृह्यते तत्र मरालकुलमूलदलानि रूटक्स् इति कदाचित् उच्यते इदानीम् अस्माभिः यदि तत्र समूहस्य एक्स् स्क्वयर् इति गृह्यते तर्हि मूलशब्देन रूट् आफ् एक्स् स्क्वयर् तत् एक्स् भवति इदानीं तत्र वदति मरालकुलमूलदलानि इदानीम् एक्स् बै टु इति अत्र यद्वर्तते तदेव अत्र अनेन सूचितं मरालकुलमूल एक्स् भवति दलशब्देन अर्धम् दल इत्यनेन विभागः सामान्यतः ज्ञायते परन्तु विभागः क्रियते चेत् अर्धविभागः सामान्यतः क्रियते अतः तत्र मूलदलानि दलानि सप्त इत्युक्तौ तत्र अद्यत्वे 7x by 2 इति यदि लिखामः तदेव मरालकुलमूलदलानि सप्त तीरे तीरे इत्युक्तौ तडागः कश्चन वर्तते तस्य तीरे विलासभरमन्थरगण्यवश्यं विलासभर एब्सोल्युट्लि प्लेफुल् स्पोर्टिङ्ग् विलासभर मन्थरगाणि मन्थर इत्युक्तौ विलम्बेन गमनम् इत्यर्थः सो नाट् रन्निङ्ग् ओके तत्र मन्थरगाण्यपश्यम् अपश्यम् ऐसा कुर्वच्च केलि कलहं कलहं सयुगम् इदानीं पश्यतु अत्र चित्रे अयमेव विषयः वर्णितः सो दे आर् आल् सो स्लोलि वाकिङ्ग् आस् दे लैक् ओके नो हरि नथिङ्ग् एते तीरे गच्छन्ति अनन्तरं कुर्वच्च केलि कलहं कलहं सयुग्मम् इति कथयति तत्र कलहं सयुग्मम् इति तत्र अनेन किं द्योतितम् तत्र अनेन तत्र तत्र पतिपत्न्योः संयोगः कुर्वच्च केलि कलहम् इति केलि केलि कलहम् इति अनेन इदं सूचयति कलहं सयुग्मम् शेषम् एतदेव शेषं भवति वद मरालकुलप्रमाणम् इत्युक्तौ तत्र एत अस्य विषये वर्णनं कृतम् अस्य विषये वर्णनं कृतं सा च एक्स् स्क्वयर् किम् इति अर्थः अथ च तत्र अस्माभिः अद्यत्वे क्वाड्राटिक् साल्विङ्ग् इति यदुच्यते तदेव अत्र प्रश्नरूपेण तत्र भास्कराचार्यैः कृतः अत्र पश्यतु तत्र विचित्रचित्र उदाहरणम् इति कश्चन विचित्र उदाहरणचित्रणम् इति अस्माभिः
तत्र एतादृश उदाहरणानि अद्यत्वे न गणितग्रन्थेषु उपलभ्यन्ते. समथिङ्ग् ड्रान् फ्रम् फ्लोरा अण्ड् फौना, तत् तत् अस्य पश्यामः. अथ च पश्यतु रमणीयपदविन्यासः अत्र दृश्यते. तत्र मराल कुल मूल दल सर्वत्र अत्र पश्यतु फैव् टैम्स् लकार. सो ब्यूटिफुल् मराल कुल मूल दलानि सप्त. तत्र महाप्राणघटितवर्णः कोऽपि नास्ति अत्र. कोमलपदैः वर्ण्यते तीरे. पुनः पश्यतु विलासभर मन्थरगाण्यपश्यम्. एकं शब्दं विहाय अन्यत् किमपि नास्ति. अनन्तरं तत्र कुर्वच्च केलि कलहं कलहं संयुग्मं. ककारः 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 कलकल इति पुनः आयाति. पश्यतु कलहं कलहम् इति वर्तते. यमकमिति व्यवहारः शब्दालङ्कारेषु. यमकमिति व्यवहारः न केवलम् एकस्य अक्षरस्य पुनः पुनः कथनम्, अपि तु अक्षरसमूहानां पुनः पुनः कथनं. तत्र भिन्नेषु अर्थेषु सत्यं कलहं संयुग्मं शेषं जले वदमरालकुलप्रमाणम् इति. तत्र अत्र पश्यतु रमणीयपदविन्यासः. तत्र नानाछन्दः प्रयोगः अपि अनेन क्रियते. तत्र आर्यभटीयग्रन्थः इति अस्माभिः दृश्येत. तर्हि एकस्यैव प्रयोगः क्रियते. आर्याच्छन्दसः क्रियते प्रयोगः. तत्र एक एव छन्दः तेन प्रयुक्तः. तद्वदेव ब्रह्मगुप्तरचितब्रह्मस्फुटसिद्धान्तेऽपि एकच्छन्दः एव प्रयुक्तः, एकश्छन्दः. अत्र तु तत्र प्रायः त्रयोविंशतिः छन्दाः अनेन प्रयुक्ताः. 23 टैप्स् आफ् मीटर्स् अत्र अनेन बाले मराल कूल मूल दलानि सप्त. इदं तु तत्र वसन्तदलकाय वसन्तदलकातभजाजगौगः. तत्र वसन्तलकावृत्ते अत्र रमणीय उदाहरणं. तत्र अलङ्काराणामपि उपयोगः इति मया उक्तम्. अत्र शब्दालङ्कारः स्पष्टतया भवता गृहीतः. अथ च तत्र संक्षिप्तप्रस्फुटकटनम् इति आदौ संक्षिप्ताक्षरकोमलामलपदैः इति प्रयोगः कृतः. तदपि अत्र अस्माभिः द्रष्टुं शक्यते. अथ च तत्र भास्कराचार्यप्रणीतग्रन्थेषु न केवलं तत्र उदाहरणे एतादृश रमणीयता आपादिता, अपि तु सूत्रकथनेऽपि एवमेव क्रियते इति. एतदर्थम् अन्यदेकम् उदाहरणम् उच्यते, तदनन्तरम् अग्रे गच्छामः. इदानीम् अग्रे अयं विषयः अत्र लीलावत्यां संकलितम् इति एकः विषयः प्रतिपाद्यते. अत्र दोधकवृत्तेन एतत् प्रतिपादितं. सैकपदग्नपदार्धमथैकाद्यङ्कयुतिः किल संकलिताख्या साध्वियुतेन पदेन विनिग्नी स्यात्त्रिहृता खलु संकलितैक्यम् इति. अत्र एकादिसङ्ख्यानां संकलनं संकलितत्वम् अस्ति. यथा 1+2+3+4 इति n×n+1/2 इति सूत्रस्य कथनम् अस्ति. सैकपदघ्नपदार्थं यदि एन् इति पदम् अस्ति, पदानां सङ्ख्या, तर्हि सैकं n+1 भवति. सैकपदघ्नम् इत्युक्ते गुणितम् इत्यर्थः. केन गुणितम्? पदार्थेन अथवा पदार्थं n/2 पदार्थं केन गुणितं? सैकपदेन गुणितं n/2 एन् इत्यस्य अर्धं, सन् पदस्य अर्धम् एकेन सहितपदेन गुणितम् n/2 × n+1 सैकपदघ्नपदार्थं किं भवति? सङ्कलितं भवति. एकाद्य अङ्कयुतिः एक आदिः, एकम् आदौ अस्ति, अनन्तरम् एकैकम् अधिकं भवति. एकादि अङ्कानां युतिः, युतिः इत्युक्ते योगः, सम् एतेषाम् अङ्कानां संयोग योगेन किं लभ्यते इति गणयितुम् एतत् सूत्रम् अस्ति. तस्य नाम अस्ति सङ्कलितम् इति. अतः सङ्कलिताख्या, आख्या इत्युक्ते नाम,
एषा गणना संकलिताख्या अस्ति। एतादृशानि संकलितानि योजयामश्चेत् संकलित ऐक्यम् इदानीं 1 1 प्लस 2 1 प्लस 2 प्लस 3 इति एवं संकलितानां संकलनं संकलितानां योगं यदि कुर्मः यदि कर्तुम् इच्छामः तर्हि सा द्वियुतेन पदेन विनिघ्नी एन प्लस टू द्वियुतेन पदेन विनिघ्नी अत्र वर्णेन दर्शितं विनिघ्नी विनिघ्नी इत्युक्ते गुणितम् इत्यर्थ गुणिता इत्यर्थ सा संकलिता द्वियुतेन पदेन द्वियुक्तेन पदेन गुणित गुणिता त्रिहृता तत्र एकं द्वे इति पूर्वमेव आसीत् इदानीं त्रीणि इति अत्र भिन्नराशौ तत्र छेद छेदे आगतं हारः डिनोमिनेटर् मध्ये त्रि आगतं तत्र त्रिहृता खलु संकलितैक्यम् एतत् संकलितसंकलितम् इति अपि उच्यते अत्र संकलितैक्यम् इति अत्र वर्णितम् अस्ति सैकपदघ्नपदार्धमथैकाद्यङ्कयुतिः किल संकलिताख्या सा द्वियुतेन पदेन विनिघ्नि स्यात् त्रिहृता खलु संकलितैक्यम् इति अत्यन्तं संक्षिप्तरूपेण अत्र सुन्दररूपेण प्रतिपादितम् अस्ति। अत्र एतदेव स्वारस्यं पश्यतु अत्र सूत्ररूपेण फार्मुला इति यदुच्यते तत् फार्मुलाद्वयम् एकेन पद्येन तत्र उक्तम् सामान्यतः अस्माभिः इदानीं यत् अवगम्यते पाठशालायाः अध्ययनेन एतावदेव अवगम्यते ओन्लि दिस् इस् नोन् एतत्तु न पठ्यते मया तु न स्मर्यते एतादृश अध्ययनं तु तत्र पाठशालायां न कृतं परन्तु एतेषामपि उपयोगः बहु भवति इति मनसि निधाय एतदपि भास्कराचार्यैः अत्र एकस्मिन्नेव पद्ये सूचितमस्ति तत्र केवलं दिस् इस् फस्ट् आर्डर् सम्मेशन् इति अस्माभिः वक्तुं शक्यते ज़ीरोत् आर्डर् सम्मेशन् इत्युक्तौ किं भवति वन् प्लस् वन् प्लस् वन् प्लस् वन् अप् टु एन् टैम्स् क्रियते चेत् केवलं एन् इति भवति तदनन्तरं किं भवति एन् इण्टु एन् प्लस् वन् बै टु इति भवति तदनन्तरं किं भवति एन् इण्टु एन् प्लस् वन् इण्टु एन् प्लस् टु बै त्री इति भवति एवं केत् आर्डर् सम्मेशन् भवति चेत् एन् प्लस् के बै के इति एवं रूपेण डिनामिनेटर् मध्ये के फ़ेक्टोरियल् भवति इत्येवं रूपेण अस्माभिः ज्ञातुं शक्यते अस्य च तत्र बहुत्र उपयोगः भवति इति सूचयितुं तत्र नारायणपण्डितः इति कश्चन आसीत् सः इमं पद्यं रमणीयपद्यं रचितवान् तत्र पश्यतु प्रश्नः एवं प्रतिवर्षं गौः सूते इत्युक्तौ एव्री इयर् The cow gives birth to a calf. Tadavi gauhu itteva svikurma. Gauhu ittittau dhenuhu. Tatra female calf. Iti svikurma. Prati varashangau sute. Varashatritayena garnagidasyaha. Ittittau dhenuhu. Yadatu varashatrayam bhavati ayu. Tadanim punaha sahapi sute. Sahapi. सापि गौः सूते इति तत्र वर्षत्रितयेन तर्णकी तर्णकी इत्यस्य अर्थः काफ् इति आङ्ग्लभाषायां तर्णकी तस्याः विद्वन् विंशतिवर्षैः गौरेकस्याश्च सन्ततिं कथय इन् 20 इयर्स् टेल् मी वाट् विल् बि द टोटल् नम्बर् आफ् कोफ् यु विल् हेव् इति विद्वन् विंशतिवर्षैः गौरेकस्याश्च सन्ततिं कथय एतद् वस्तुतः 2744 प्लस् वन् इति भवति प्रायः तदेव अहं चिन्तयामि एतत्तु अस्य विज्ञानेन विना कदापि किमपि वक्तुं शक्यते गणयितुं न शक्यते अतः सामान्यतः ज्ञातव्यं न केवलं सङ्कलितस्य सङ्कलितं सङ्कलितसङ्कलितसङ्कलितसङ्कलितसङ्कलितैक्यम् इति वक्तव्यं तत्र तत् अत्र तदर्थं तत्र अन्यत् सूत्रमस्ति सामान्यतः रूपेण अवगन्तुं परन्तु भास्कराचार्येण एतावता रचितमस्ति अतः न केवलं तत्र उदाहरणे वैचित्र्यं तत्र सूत्रवर्णनावसरे अपि फार्मुला कथनावसरेपि तत्र वैचित्र्यं यथा दैकपदघ्नपदार्थमथैकात्
तत्र कथनेनैव स्टेप् स्टेप् इति ज्ञायते पश्यतु सैक पद पदार्थ मथैक तत्र स्टेप्स् सम्मेषन् सम्मेषन् इत्युक्तौ स्टेप् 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 इत्येव भवति तथा यथा वा तत्र आरोपणम् आरोहणं तद्वत् तद्वत् तद्वदेव अत्र पद्यं वर्तते इति तत्र यत् पद्यं यदर्थं रचितं तद् मनसि निधाय तादृशवृत्तप्रयोगः अपि अनेन कृतः इति भाति अनेन आचार्येण तदपि तत्र ग्रन्थस्य विषये मया यदुक्तं तत्र नानाच्छन्दः प्रयोगः इति तत्र नानाच्छन्दप्रयोगः तत्र सावबोधं तत्र रचितवान् इति अयमपि विषयः अस्मात् ग्रन्थात् बोध्यः वर्तते अनन्तरं तत्र भास्कराचार्येण महान् प्रयासः विहितः कुत्र विहितः इत्युक्तौ अध्ययने अध्यापने शिष्याणाम् अवबोधने तत् कथमस्माभिः ज्ञायते इत्युक्तौ एकं शिलाशासनम् उपलभ्यते तत्र अस्माभिः अत्र महेशः मित्राः अन्ये छात्राः आसन् सकृत् अस्माभिः स प्रदेशः गतः तत्र चङ्गदेव नाम तस्य पौत्रः आसीत् भास्कराचार्यस्य तत्र तेन एकं शिलाशासनं कृतम् अस्ति तत्तु इदानीं प्रायः 800 वर्षाणि जातानि इदमेव तत्र युष्माभिः चित्रे यद् दृश्यते इदमेव तत् महता प्रयासेन अस्माभिः तत्र गत्वा चित्रमेकं स्वीकृतम् तत्र बहवः विषयाः अनेन लिखिताः तेषु विषयेषु कानिचन पद्यान्यपि वर्तन्ते भास्करस्य प्रज्ञाबोधकानि पद्यानि तदिदानीम् अग्रे अस्माभिः वर्ण्यते एतत् शिलाशासनं कुत्र वर्तते इत्युक्तौ वस्तुतः सम्प्रति तत्र चालिस्गाम् इति कश्चन प्रदेशः अत्र प्रसिद्धः वर्तते तत्र कुत्र वर्तते इति महाराष्ट्रदेशे तदपि अत्र सूचितमस्ति तत्र इदानीम् उपलभ्यते कथम् उपलभ्यते इत्युक्तौ एकस्मिन् मन्दिरे उपलभ्यते तथैव एतद् पूर्वं कृतं वा इति पृच्छायां तथा नास्ति वस्तुतः तेन कश्चन मठः स्थापितः तस्मिन् मठे तत्र वस्तुतः शिलाशासने अन्ततः एतदपि लिखितम् अस्ति यत् तत्र ये ये वर्तन्ते समुदाये ते सर्वे अत्र आगत्य साहाय्यं कुर्वन्तु किमर्थं कुर्वन्तु इत्युक्तौ तत्र अध्ययनपरम्परायाः अभिवृद्ध्यर्थं कुर्वन्तु इति तदर्थं मठः कश्चन स्थापितः तत्र तत्र एतत् स्थापितम् अस्ति इति अस्माभिः तत्र राज्ञा कियद्देयम् इत्यादि तत्र निर्दिष्टमस्ति तत्र समुदायेन किं कार्यम् इत्यादि तच्च कृपया ईश्वरकृपया तत्र भौजी भौदाजी इति कश्चन आसीत् तत्र तेन इदं प्रथमतया तद् दृष्टम् अनन्तरं केल्हान् इति कश्चन तेन एपिग्राफिया इण्डिका मध्ये इदानीं तत्र पश्यतु एतच्च प्रायः 150 वर्षेभ्यः प्राक् अद्य अस्माभिः महान् प्रयासः विहितः पठितुं तत्र पठितुं न शक्यते तत्र अक्षराणि अत्यन्तं शिथिलीभूतानि वर्तन्ते तत्र एतत् तत्र एतदपि विच्छिन्नं तदपेक्षया अक्षराण्यपि तत्र तत्र इदानीं तत्र ये किं जातम् इत्युक्तौ तत्र एतदर्थमेव इदं चित्रमपि अत्र स्थापितमस्ति तत्र युष्माकं परिज्ञानाय तत्र मन्दिरम् एवमस्ति सर्वं त्रुटितं मे बी ड्यू टु मोगल् इन्वेशन् इत्येव अस्माभिः तत्र श्रूयते तत्र तत्र मठात् तत्र मन्दिरं प्रविष्टं मन्दिरञ्च तत्र शिथिलीकृतम् अतः एतत् क्वचित् अन्तः आसीत् महता प्रयासेन अस्माभिः अयं दृष्टः तत्र चङ्गदेवेन च भास्कराचार्यनिबद्धशास्त्रविस्तारहेतोः इति तत्र वर्तते तत्र मठः किमर्थं स्थापितः इत्युक्तौ भास्कराचार्यनिबद्धशास्त्रविस्तारहेतोः इन् आर्डर् टु प्रमोट् द स्टडीस् इति अद्यत्वे उच्यते खलु तदेव शास्त्रविस्तारहेतोः प्रमोशन् इदानीं संस्कृत प्रमोशन् फौण्डेशन् संस्कृतभारती इत्यादि इदानीं संस्कृतस्य प्रमोशन् क्रियते तद्वदेव अत्र तत्र तन्निबद्धग्रन्थ प्रमोशन् इदानीं तत्र यत् प्रचलति लीलावती तदपि प्रमोशन् आफ् लीलावती
अस्माभिः तदेव इदानीं क्रियमाणम् अस्ति यदर्थं मठः स्थापितः यदर्थं शिलाशासनं कृतं तदिदानीम् अस्माभिः निर्वर्त्यते इति महता प्रमोदेन अग्रे प्रसरामः तत्र एतद्विषये महेशः किञ्चित् वक्ष्यति भास्करस्य वंशावलिः अत्र भास्करस्य पौत्रः चङ्गदेवः इति इदानीमेव उक्तं तर्हि भास्करस्य पुत्रः कः इत्युक्ते अत्र लक्ष्मीधरः इति भास्करस्य पिता महेश्वरः तत्र पितामहः प्रभाकरः तस्यापि पितामहः भास्करभट्टः तस्य पिता त्रिविक्रमः इति एवम् अत्र वंशावलिः दर्शिता अस्ति तत्र भास्कराचार्यस्य भ्राता श्रीपतिः तत्पुत्रः गणपतिः तत्पुत्रः अनन्तदेवः महेश्वरश्च इति तत्र एवं चङ्गदेवस्य उल्लेखेन अस्माभिः ज्ञायते तत्र महेश्वराचार्यः अपि महान् विद्वान् इति भास्कराचार्यस्य प्रशस्त्या तत्र ज्ञायते अस्माभिः अग्रे श्लोकाः सन्ति तत्र वस्तुतः शिलाशासनद्वयं दृश्यते एकं तु अत्यन्तं शिथिलीभूतं वर्तते एतत् पठितुम् अयोग्यम् अन्यत् पठितुं योग्यमपि किञ्चित् वर्तते तत्र अनन्तदेवेन इति अन्यत्र अन्यस्मिन् मन्दिरे अस्माभिः तदपि दृष्टं तत्र इमौ तत्र अनन्तदेवौ अनन्तचङ्गदेवौ इमौ महदुपकृतौ कृतवन्तौ तत्र नो चेत् इदानीं तद्विषये अस्माभिः किमपि नावगम्येत अतः महान् उपकारः तैः आचरितः तत्र पद्यानि इमानि तत्र दृश्यन्ते उद्भटबुद्धिर्भाट्टे साङ्ख्येः सङ्ख्यः स्वतन्त्रधीस्तन्त्रे वेदे अनवद्यविद्यः शिल्पादिषु कलासु स्वच्छन्दो यश्छन्दसि शास्त्रे वैशेषिके विशेषज्ञः यश्रीप्रभाकरगुरुः प्रभाकरदर्शने कविः काव्ये बहुगुणगणितप्रभृति बहुगुणगणितप्रभृतिस्कन्धत्रिदये त्रिनेत्रसः द्विबुधाभिवन्दितपदः जयति श्रीभास्कराचार्यः पश्यतु अन्ततो गत्वा कथयति विबुधाभिवन्दितपदः आदौ मया तस्मिन् उक्तं खलु विबुधाभिवन्दितपदः भास्कराचार्यः जयति कथं जयति त्रिनेत्रसमः अल्मोस्ट् फेमस् शिवा कस्मिन् विषये स्कन्धत्रितये स्कन्धत्रयं नाम तत्र ज्योतिषशास्त्रं स्कन्धत्रयघटितम् इति व्यवहारः वर्तते होरास्कन्धः संहितास्कन्धः गणितस्कन्धः इति स्कन्धत्रयं तत्र स्कन्धत्रये व्ययं प्रवीणः भास्करः इति बोधयितुं कथयति स्कन्धत्रितये त्रिनेत्रसमः अनन्तरं कविः काव्ये तदपि अस्माभिः दृष्टमेव कविः काव्ये अनन्तरं प्राभाकरदर्शने मीमांसायाः कश्चन विभागः भट्टः भट्टपक्षः प्राभाकरपक्षः इति पक्षद्वयं तत्र वर्तते प्राभाकरदर्शने प्रभाकरगुरुः जस्ट् लैक् दि ओरिजिनेटेड् फौण्डर् इति वर्णे शास्त्रे वैशेषिके विशेषज्ञः तत्र लाजिक् इति उच्यते खलु तस्य प्रारम्भः तत् तदानीं तत्र वैशेषिकशास्त्रम् अनन्तरं न्यायशास्त्रम् इत्यादि वर्तते स्वच्छन्दो यश्छन्दसि इत्यादिकम् अवगतमेव तत्र स्वच्छन्दः छन्दसि भवति शिल्पादिषु कलासु आर्किटेक्चर् इति उच्यते खलु ज्योमेट्रि इत्यादि अपि शिल्पादिषु कलासु वेदे अनवद्य विद्यः His knowledge was absolutely blemishless with respect to Vedic scriptures. Vede anavadya vidyaha analpa shilpadi kalasu. Tatra tatav prak sankhye asankhyaha. Asankhyaha means there cannot be no one who is comparable to him. Itartha.
सांख्ये असंख्यः उद्भटबुद्धिः भाट्टे स्वतंत्रधीः तंत्रे तंत्रे इत्युक्तौ सामान्यतः शास्त्रेषु इत्यर्थः तत्र बहुशास्त्रविदयम् इति अनेन जङ्गदेवरचितपद्येन अस्माभिः अवगम्यते तादृश भास्कराचार्यस्य कृतिः लीलावती अतः तत्र प्रभावः बहुत्र अस्माभिः अनुभोक्तुं शक्यते अथ च तत्र नृसिंहदैवज्ञः इति कश्चन आसीत् नृसिंहदैवज्ञः तत्र स्वीये व्याख्याने आदौ भास्कराचार्यस्य प्रशस्तिं करोति नृसिंहदैवज्ञेन किं कृतम् इत्युक्तौ तत्र आदौ अनेन वासनाभाष्यस्य भाष्यम् इट् इस् काल्ड् सूपर् कमेण्ट्रि सूपर् मीन्स् वन् आफ्टर् द अदर् सूपर् इति उभयथापि भवति तद्वत् अत्र तेन रचितमस्ति नृसिंहदैवज्ञः तत्र नृसिंहदैवज्ञः आदौ एवं वक्ति पश्यतु परन्तु रमणीयं गद्यं तत्र अहं वदामि पुनः वदतु अथ शाण्डिल्य मुनिवर गोत्रावतं सः कुम्भोद्भवालङ्कृत दिगङ्गनाभरण सर्वस्वम् सह्यकुलाचलाश्रितविज्जलविड नगरनिवासी पवित्रिकदण्डकारण्यः अत्र इदानीं तत् अग्रे वर्ण्यते इदानीम् एतावता पश्यामः तत्र वस्तुतः तत्र यद् गद्यम् अस्ति तद् गद्यं भास्करः कस्मात् देशात् समागतः तेन किं किम् अधीतं तस्य के के गुणाः आसन् इत्यादि सर्वम् अत्र सङ्गृहीतम् अस्ति अत्र पश्यतु शाण्डिल्यमुनिवरगोत्रावतं सः अवतं सः इत्यस्य शब्दस्य अर्थः आभरणम् तथा च शाण्डिल्यमुनिवरगोत्रावतं सः हि वास् एन् आर्नमेण्ट् टु दि लीनियेज् इति वर्णयति शाण्डिल्यमुनिवरगोत्रावतं सः कुम्भोद्धवालङ्कृतदिगङ्गनाभरणसर्वस्वम् तत्र पश्यतु कुम्भोद्भवशब्देन अगस्त्यः उच्यते अगस्त्यः इति कश्चन मुनिः आसीत् तस्य कुम्भसम्भवः इत्यपि वर्णनं क्रियते कुम्भोद्भवालङ्कृतदिगङ्गनाभरणसर्वस्वं तत्र साहित्यकारैः उच्यते रमणीयार्थप्रतिपादकशब्दः काव्यम् इति तद्वत् अयं शब्दः रमणीयशब्दः कुम्भोद्भवालङ्कृतदिगङ्गनाभरणसर्वस्वं दिक् means direction tara kumbhodbhava alankrita dik ittu yatra kumbhodbhava asi sadik tadisha digangana iti atra rupakalankara so the dik yataha strilinga shabda ataha angana iti tatra stritvena varnana digangana bharana sarvasvam so this direction तत्र तत्र भारतदेशं यदि स्वीकुर्मः तर्हि तत्र एवं वर्तते खलु मालारूपेण तत्र तद्देशे तत्र एवं भवति एवं खलु भवति तत्र विन्ध्याचलस्य अधोदिग्भागे विद्यमानानां सर्वेषां तत्र वर्णनम् अत्र कृतमस्ति तत्र सौत् इति किमपि वक्तुं तत्र कुम्भोद्भवालङ्कृत अगस्त्यस्य प्रसिद्धिः दक्षिणदेशे
अतः वस्तुतः महाराष्ट्रदेशोऽपि यः वर्तते अत्र कर्णाटकीयाः कथयन्ति अद्यत्वे भास्कराचार्यः कर्णाटकदेशे उत्पन्नः महाराष्ट्रीयाः कथयन्ति अत्र उत्पन्नः इति यद्वा तद्वा भवतु उभयन्तु उभयन्तु दक्षिणदेशान्तर्गतम् इति वयं स्वीकुर्मः अतः कुम्भोद्धवालङ्कृत दिग् इत्युक्तौ सो ही वास् एन् आर्नमेण्ट् टु दि डिरेक्षन् विच् ईस् डिस्क्रैब्ड् एस् कुम्भोद्भवालङ्कृत कुम्भोद्भवालङ्कृत दिगङ्गनाभरण सर्वस्वं कम्प्लीट् आर्नमेण्ट् देर् केनाट् बि एनिथिङ्ग् विच् इस् मोर् ब्यूटिफुल् देन् इति अभिप्रायः कुम्भोद्भवालङ्कृत दिगङ्गनाभरण सर्वस्वम् अथ च कथयन्ति सह्यकुलाचलाश्रित विज्जलविड नगर निवासी ब्यूटिफुल् अलिट्रेशन् पश्यतु विज्जलविड नगर निवासी सह्यकुलाचल सह्याद्रिः इत्युच्यते खलु अचलं नाम गिरिः अद्रिः मौण्ट् सह्यकुलाचल वै सिकलचल न चलतीत्यचल डस् नाट् मूव् सह्यगुणाचलाश्रित विज्जलविड इति तस्य नगरस्य नाम निवासी अनन्तरं पवित्रितदण्डकारण्यः पवित्रित इत्युक्तौ हि वास् प्यूरिफैङ्ग् द प्लेस् वेर् हि वास् लिविङ्ग् इत्यर्थः तत्र सज्जनाः यत्र वर्तन्ते ते पवित्रीकुर्वन्ति अतः तीर्थीकुर्वन्ति तीर्थानि इति वर्ण्यन्ते तीर्थीकुर्वन्ति तीर्थानि मीन्स् they purify the purifiers इति अर्थः तत्र सज्जनाः तादृशाः अतः वर्ण्यते पवित्रीकृतदण्डकारण्यः इति दण्डकारण्यः इति कश्चन प्रदेशः बृहत् प्रदेशः he was purifying the place itself इति अभिप्रायः कुतः एवं तदिदानीम् उच्यते हेतुगर्भविशेषणमेव भाति पश्यतु नानामकार्जितपुण्यः मखशब्देन यज्ञादिकम् अभिधीयते नानामखर्जितपुण्यः इति बहूनां यज्ञानाम् अनुष्ठानं करोति इत्यर्थः तेन सम्पादितपुण्यः अर्जितपुण्यः याज्ञिकानामग्रणीः याज्ञिकानामग्रणीः इत्युक्तौ ते ये ये यागं कुर्वन्ति ते याज्ञिकाः इति उच्यन्ते तत्र यज्ञक्रियासम्बद्धाः ये ये वर्तन्ते तेषाम् अग्रणीः अग्रणीः नाम वन् इस् फोर् मोस्ट् इत्यर्थः याज्ञिकानाम् अग्रणीः यजुःशाखिनाम् उपाध्यायः यजुःशाखिनाम् उपाध्यायः यजुःशाखिनाम् उपाध्यायः सांवत्सराणाम् आचार्यः सांवत्सराणाम् आचार्यः सांवत्सराणाम् आचार्यः काव्यनाटकालङ्कारविदाम् अध्यापयिता काव्यनाटकालङ्कारविदाम् अध्यापयिता तत्र यजुःशाखिनाम् उपाध्यायः इत्युक्तौ तस्य वेदः यजुर्वेदः इति अस्माभिः अवगम्यते अनन्तरं सांवत्सराणाम् आचार्यः इत्युक्तौ तत्र ये सिद्धान्तविदः भवन्ति ये च तत्र पञ्चाङ्गादिकं कुर्वन्ति ते सांवत्सराः इदानीम् अस्मिन् वर्षे एवं भविष्यति इति आदावेव वर्णयन्ति संवत्सरस्य फलं ते कथयन्ति इति कृत्वा एते संवत्सरा अस्मिन् दिने एकादशी अनुष्ठातव्या इत्यादि सर्वं पूर्वमेव वदन्ति खलु अतः ते संवत्सराः इत्युच्यन्ते तत्र संवत्सरस्य निर्माणे प्रवृत्ताः इति अभिप्रायः तादृशाः ये वर्तन्ते तेषां सर्वेषाम् आचार्यः काव्यनाटकालङ्कारविदाम् अध्यापयिताः नवडेस् वि हाव् ओन्ली स्पेशलैज्ड् पीपल् So in civil engineering, there will be 24 divisions. I will only look into the rods. Ityam rupena specialization kriyate khalu. Tatha nasti. Tatra doctors api evameva khalu. Nasikam drashtum kashchana. Nasikayaha antaha drashtum kashchana. Netre bahirpradesham drashtum kashchana. Antahpradesham drashtum kashchana. Adantahpradesham drashtum. Iti specialization khalu. Tadvat nasti. अत्र भास्कराचार्य बहुशास्त्रविदासीत् इति बोधयितुं काव्यनाटकालङ्कारविदां तत्र साहित्ये प्रवीणाः आसन् तेषामपि अध्यापयिताः इति वर्णनम् अनन्तरं
धीवृद्धिद उपायकर्ता ब्रह्मतुल्य वसिष्ठतुल्य सर्वतो भद्रादि यंत्र निर्माता महेश्वराचार्यनन्दनः परमकारुणिकः भास्कराचार्यः इति कथयति. तत्र पश्यतु, तत्र एतावता यदुक्तं तत्सर्वं विशेषणं जातं. धीवृद्धिद उपायकर्ता वाट् एवर् भास्करः अस्ति तेन धीवृद्धिः अभवत्. तत्र तेन यत् पाठितं तेन यद् रचितम्, इदानीं तत्र लीलावत्याख्यः ग्रन्थः अस्माभिः अधीयानः वर्तते, अध्ययनं प्रारब्धम्, अतः धीवृद्धिः भविष्यति. फलं धीवृद्धि धीवृद्धिद उपायकर्ता. न केवलं तत् ब्रह्मतुल्यवसिष्ठतुल्य सर्वतो भद्रादियन्त्रनिर्माता इत्युक्तौ, तत्र सर्वतो भद्रयन्त्रः इति कश्चन यन्त्रविशेषः. तत्र यन्त्रो नाम तत्र श्रीयन्त्रं धीयन्त्रम् इति धीयन्त्रम् इति अन्तः वर्तते. अस्य धीयन्त्रस्य उपयोगः अस्माभिः न क्रियते सम्यक्, यन्त्राणाम् उपयोगे प्रवृत्ताः. तत्र यन्त्रनिर्माणं तावत् धीयन्त्रेण क्रियते, तत् ज्ञातव्यम्. तत्र अयं कथयति ब्रह्मतुल्यवसिष्ठतुल्य सर्वतो भद्रयन्त्र, सर्वतो भद्रादि यन्त्रं नाम तत्र सर्वतो भद्रयन्त्रम् इति कश्चन यन्त्रस्य नाम वर्तते. तत्र तत्र यथा वा श्रीयन्त्रं धीयन्त्रम् इत्यादि तेषां तत्र कोणादिकम् एतत् सर्वं स्यात्. न केवलं तत् तत्र तत्र अत्र इदम् अक्षरं स्यात्, अत्र इदं स्यात् इत्येवं रूपेण तत्र तत्र अस्माभिः लिख्यते. तत्र तत्र अक्षरेण वा भवितुमर्हति, तत्र सङ्ख्यया वा भवितुमर्हति, तस्यापि सर्वतो भद्र इति मेजिक् स्क्वेर् इति उच्यते खलु, तस्यापि सर्वतो भद्र इति नाम्ना व्यवहारः गणितग्रन्थेषु भवतु. अत्र तु वस्तुतः मेजिक् स्क्वेर् इति मास्तु, तत्र सर्वतो भद्रयन्त्रम् इति तत्र भास्करेण वस्तुतः तत्र ज्योतिषाचार्यः खलु अयम्, अतः तत्र ग्रहणान्दर्शनार्थं यन्त्रादिकं, तत्र लोके क्षेमं यथा भवेत्, यत् योगश्च यथा भवेत्, योगक्षेमौ योगक्षेमं वहाम्यहम् इति नेल्लैसि कथयति. तत्र वस्तुतः योगक्षेमं वहाम्यहम् इति भास्कराचार्यः अपि तत्र पश्यतु महाराष्ट्राणाम् आश्रयः इत्यनेन सूचितम्. महाराष्ट्राणाम् आश्रयो नाम राष्ट्राणाम् आश्रयो नाम सो हि वास् साट् आफ्टर् बै किङ्ग्डम्स् इत्यर्थः. महाराष्ट्रं नाम बहवः विस्तृताः ये ये प्रदेशाः वर्तन्ते तत्र तत्र राजानो भवेयुः, तेषां सर्वेषाम् आश्रयः कुतः, यतः अयं सांवत्सराणाम् आचार्यः. इवन् टुडे सम् आफ् अवर् मिनिस्टर्स् विल् गो टु अस्ट्रालजर्स् खलु भवन्ति. तद्वदेव अत्र महाराष्ट्राणाम् आश्रयः प्रिडिक्ट् इति तत्र तेषाम् आश्रयः महेश्वराचार्यनन्दनः परमकारुणिकः अबण्डण्ट्लि कम्पाशनेट् इत्यर्थः. परमकारुणिको नाम श्रीभास्कराचार्यः. अनन्तरम् एकमेव अवशिष्टं वर्तते, तत् अत्यन्तं क्लिष्टं पदं, तस्य व्याख्यानम् अवश्यम् इदानीं क्रियते. पश्यतु श्रीधरब्रह्मगुप्त एकं बृहत् पदं, तत्र प्रथमतः अहं सकृत् पठामि. श्रीधरब्रह्मगुप्तलल्लचतुर्वेदाचार्यनिर्मितापारगणितार्णवविचारवारीरिङ्गत्सन्देहसन्दोहग्राहगृहीतान्.
इति एकं पदं समस्तं पदम् इदानीं तत्र संस्कृताध्ययने प्रविष्टाः यूयं सर्वे एतादृशपदानां प्रयोगे महत् सौन्दर्यमस्ति. पश्यतु, श्रीधर ब्रह्मगुप्त लल्ल चतुर्वेदाचार्य निर्मित. वदतु. श्रीधर ब्रह्मगुप्त लल्ल चतुर्वेदाचार्य निर्मित. श्रीधर ब्रह्मगुप्त लल्ल चतुर्वेदाचार्य निर्मित. अपार गणितार्णव विचारवारि रिंगत. अपार गणितार्णव विचारवारि रिंगत. अपार गणितार्णव विचारवारि रिंगत. संदेह संदोह ग्राह गृहीतान् उद्दिधीरुषुः. संदेह संदोह ग्राह गृहीतान् उद्दिधीरुषुः. संदेह संदोह ग्राह गृहीतान् उद्दिधीरुषुः. दिस इज द मोस्ट ब्यूटीफुल एपिटेट. तत्र ग्राह गृहीतान् उद्दिधीरुषुः. ग्राहो नाम क्रोकडैल इति उच्यते. मकर मकर राशि ग्राहः. तत्र ग्राहगृहीतान् उद्दिधीर्षु. यदा गजेन्द्रस्य विष्णुः कृतवान् तद्वत् पीपल् हु आर् काट् बै दिस् क्रोकडैल् इन् आर्डर् टु रिलीव् देम् उद्दिधीर्षुः मीन्स् लिफ्टिङ्ग् देम् अप् इत्यर्थः. उद्धर्तुमिच्छा उद्दिधीर्षः. तत्र गृहीतुः कस्मात् सन्देह सन्दोहात्. सन्देहो नाम सन्देहः डौट्. सन्दोहः समूहः. So those who have been caught by the various kinds of doubts in their mind. Tat katham utpadyate ityukto tatra uchyate sri sara brahma gupta lalla chaturveda acharya nirmita. So bahuvaha acharyaha purvam grantham rajitavantaha. Tesham adhyayanena kadachit sandehaha syat. Sandeha sandohaha syat. Apara garitarnava iti visesham. Visesham. Apara means this is a huge ocean. Ganita arnava. Arnava means ocean. Ganitasya. So the mathematics involved in astronomy and mathematics. Ganita arnava vicharavari hinkat. Vicharaha kriyate chetadanin bhavaha sandehaha udbhavanti. Vari iti here sanyam sabdena jalam. Vicharavari hinkat. सो तत्र रिङ्गत इति शब्दप्रयोगः रमणीयः कश्चन अनेन कृतः वर्तते. तत्र वाटर् मूव्स् इन् सार्ट् आफ़् वेव्स् एवं रूपेण. तत्र एते सर्वे तत्र मकराः वर्तन्ते सन्देहरूपेण. तैः ग्रस्तः कश्चन चेत् सिद्धान्तशिरोमणिं पठतु लीलावतीं पठतु. बुद्धिधीर्षुः सिद्धान्तशिरोमणिं प्रणिनाय परमकारुणिको भूत्वा इमं ग्रन्थं रचयामास इति वर्णयति. एतावता इदानीं कक्ष्यां समापयामः. अनन्तरम् अग्रे अग्रे किं नमो नमः महोदय समापयामः. शान्तिमन्त्रं वदित्वा समापयामः. महान् महान् सन्तोषः महोदय. सादर प्रणाम. भवतु इदानीं तत्र प्रश्नोत्तररूपेण किञ्चित् भवति वा अथवा समयं तु अभवत् महोदय. यदि श्वः करोमि चेत् सम्यक् भवति. तर्हि भवतु इदानीं तर्हि विरमामः. विरमामः महोदय. केचन जनाः पृच्छन्ति स्लैड्स् इतोपि लभ्यते वा